जय दुर्गे भवानी। आज म हजुरहरुलाई श्री दुर्गा सप्तशती चण्डीको पाठ श्रवण गराउन गइराखेको छु। हजुर हामीलाई थाहा छ माता भवानी दुर्गाको अत्यन्त प्रिय पाठ रहेको छ चण्डीको पाठ। हामीले यस चण्डी पाठलाई यो दसैँको नवरात्र होस् वा कुनै पनि वर्षका चारवटै नवरात्रमा सकिन्छ भने नौ दिनसम्म, नत्र भने पाँच दिन पनि नसके तिन दिन, नत्र भने एक दिन भए पनि एक दिनमा एक आवृत्ति हामीले श्रवण गरेर यदि माता भवानीसँग प्रार्थना गऱ्यौँ, हे आमा मलाई दुःखबाट पार गराइदिनुहोस्, आफ्ना कामनाहरू आमासँग प्रार्थना गऱ्यौँ भने अत्यन्त यो सिद्ध पाठ भएको कारणले गर्दा हामीलाई भगवती जगदम्बिका दुर्गा भवानीको प्रत्यक्ष कृपानुभूति हुनेछ। यस्तो दिव्य पाठ हजुरहरूले घरमा ब्राह्मणलाई बोलाएर गराउन पनि सक्नुहुन्छ, जानेकाहरूले आफै गर्न पनि सक्नुहुन्छ र हामीहरूले तपाईँहरूलाई यो पाठ श्रवण गराउनेछौँ। हजुरले घरमा गुन्जाउनुहोस् र यो पाठ हुने जरी हजुरहरू पूजा पाठ सकिसकेपछि होइन प्रार्थना गरेर यो पाठलाई श्रवण गर्नुहोस्। अवश्यमेव हजुरलाई दिव्य अनुभूति र अनन्य कृपाको अनुभूति गर्नुहुनेछ र हजुरको जीवनमा भएका दुःख कष्ट आपत्ति विपत्ति सन्तानको कमी सबै दुःखबाट आमाले पार गराउनुहुनेछ। म अब हजुरहरूलाई प्रथम अध्यायदेखि तेह्रौँ अध्यायसम्म पाठ श्रवण गराउनेछु र अगाडिका भिडियोहरूमा हामीले कवचहरूको विषयमा हजुरहरूलाई पाठ श्रवण गराएका छौँ, त्यो पाठहरू पनि त्यहाँ श्रवण गर्न सक्नुहुनेछ। हामीले यहाँ चाहिँ शुद्ध चण्डीको मात्रै पाठ गर्नेछौँ। हजुरहरूले फुल र जल तयार गर्नुहोला र चाहिँ मैले विनियोगभन्दा जल छोड्नुहोला र चण्डी पाठ गर्दा हामीले इति शब्दको, बध शब्दको, अध्याय शब्दको र समाप्त शब्दको उच्चारण गर्नु हुँदैन, हातमा लिएर पढ्नु हुँदैन भनेर शास्त्रमा बताइएको छ। त्यसै कारणले गर्दा हामीले यसलाई ख्याल गरेर पाठलाई अगाडि लानेछौँ। हातमा जल लिनुहोस्। ओम प्रथमोत्सव विनियोग, ओम प्रथम चरित्रस्य ब्रह्मा ऋषि महाकाली देवता गायत्री छन्दः नर्मदा शक्तिः रक्तदन्तिका बीजम् अग्निस्तत्त्वम् ऋग्वेदः स्वरूपम् श्रीमहाकाली कृत्यर्थे प्रथमचरित्र जपे विनियोगः। जल छोडिदिनुहोस् माताजीको अगाडि र फुल लिएर माताको स्वरूपको ध्यान गर्नुहोस्। ओम खड्गम् चक्र गदे सुचाप परिघान् शूलम् भुशुण्डिम् शिरः शङ्खं सन्धदतिं करस्त्रीनयनां सर्वाङ्गभूषावृतां नीलास्मद्युतिमास्य पाददशकां सेवे महाकालिकां यामस्तौ स्वपिते हरौ कमलजो हन्तुं मधुं कैटभम्। ॐ नमः चण्डिकायै। ॐ अयं मार्कण्डेय उवाच, सावर्णिः सूर्यतनयो यमनुः कथ्यतिष्ठमः निशामय तदुत्पत्तिं विस्तराद् गदतो मम महामायानुभावेन यथमन्मन्तराधिप सबभूव महाभागः सावर्णिस्तनयो रवेः स्वारिचिषेन्तरे पूर्वं चैत्रवंशसमुद्भवः सुरथो नाम राजाभूत् समस्ते क्षितिमण्डले तस्य पालयत सम्यक् प्रजापुत्रा निवौरसान् बभूवुः वसत्रवो भूपा कोला विद्वांसिनस्तथा तस्य तैरद्भवद्युद्ध मतिप्रबलदण्डिनः न्यूनैरपि ततैर्युद्धे कोला विद्वंसिवर्जितः। ॐ ततः स्वपुरमायातो निजदेशाधिपो भवत् आक्रन्दः स महाभागस्तैस्तदा प्रबलादिभिः अमात्यैर्बलिभिर्दुष्टैर्दुर्बलस्य दुरात्मभिः कोशो बलं चापहृतं तत्रापि स्वपुरे ततः ततो मृगय व्याजेन हतस्वाम्य स भूपतिः एकाकी हयमारुह्य जगाम गहनं वनं स तत्र श्रमदा द्रक्षिण द्विजवर्यस्य मेधसः प्रशान्तस्वपदा किरणं मुनिशिष्योपशोभितं तस्थौ कश्चिच्च कालं च मुनिना तेन सत्कृतः इतश्चेतस्य विचरं तस्मिन् मुनिवराश्रमे सोचिन्तयत्तदा तत्र ममत्पाकृष्टचेतनः मत्पूर्वैपालितं पूर्वं मया हीनं पुरं हितात् मद्भृत्यैस्तैरसद्भृत्यैर्धर्मतः पालते न वा न जाने स प्रदानोमि सुरहस्ति सदा मदः मम वैरिवशं यात कान्भोगानोपलप्स्यते यममानुगता नित्यं प्रसादधनभोजनैः अनुवृत्तिं ध्रुवं त्यज्य कुर्वन्त्यन्त्यन्महीवृतां
असम्यग् व्ययशीलस्तैः कुर्वद्भिः सततं व्ययं संचिता स्वति दुःखेन स्वयं कोशो गमिष्यति। एतच्चान्यच्च सततं चिन्तयामास पार्थिवः तत्र विप्राश्रमाभ्यासे वैषमेकं ददर्श स स पृष्यस्तेन कस्त्वं भो यतुश्चागमनेऽत्र कः सशुक इव कस्मात्त्वं धर्मना इव लक्ष्यसे इत्याकरणे वचस्तस्य भूपतेः प्रणयोदितं प्रतिवाच सतं वैश्यः प्रसया वनतो नृपं वैश्य उवाच समाधिर्नाम वैश्योः मुत्पन्नो धन्यां कुले पुत्रधारै निरस्तस्य धनलोभा दशाधुभिः विहीनस्य धनर्धारै पुत्ररादाय मे धनं वनमभ्यागतो दुःखी निरस्तात् बन्धुभिः सोऽहं न वेति पुत्राणां कुशला कुशलात्मिकां प्रवृत्तिं सुजनानां च दारणां चात्र संस्थितः किं नु तेषां गृहक्षेमं मक्षिमं किं नु साम्प्रतं कथं ते किं नु सद्वृत्त्या दुर्वृत्तः किं नु मे सुतः। राजोवाच यैरिरस्तो भवान् लुब्धैः पुत्रदाराभिविर्धनैः येषु किं भवतः स्नेहमनुबन्धादिमानसं। वैश्य उवाच एवमेतत् यथा प्राह भवानस्मद्गतं वचः किं करोमि न बध्नामि मम निष्ठुरतां मनः। यैः सन्त्यज्य पुत्रस्नेहं धनलोभनिराकृतः पति स्वजनहार्दं च हार्दीति स्वेव मे मनः किमेतन्नाभिजानामि जानन्नपि महामते। यत् प्रेम प्रवणं चित्तं विगुणेष्वपि बन्धुषु तेषां कृते मे निःश्वासो दौर्मनस्य च जायते करोमि किं यन्न मनस्तेष्व प्रीतिषु निष्ठुरम्। मार्कण्डे उवाच ततस्थौ सहितो विप्र तं मुनिं समुपस्थितौ समाधिर्नाम वैश्योऽसौ स च पार्थिव सत्तमः कृत्वा तु तौ यथन्यायं यथार्हं तेन संविदम् उपविष्टौ कथः कश्चित् चक्रतुर्वैश्यपार्थिवौ। राजोवाच भगवान् स्वमहं प्रष्टु मिथ्यामेकं वदस्व तत् दुःखाय यन्मे मनसः स्वचित्ता यत्ततां विना मम त्वं गतराज्यस्य राज्यङ्गे स्वाखिलेष्वपि जानतोऽपि यथाज्ञस्य किमेतन्मुनिसत्तम अयं च निकृतः पुत्रैर्दारैर्भृत्यैस्तथोजितः स्वजनेन च सन्त्यक्तस्तेषु हार्दि तथाप्यति एवमेष तथाहं तद्वाप्यत्यन्त दुःखितौ दृष्टदोषेऽपि विषये ममत्वाकृष्टमानसौ तत्किमेतन्महाभाग यन्मोहो ज्ञानोरपि ममस्य च भवत्येषा विवेकान्धस्य मूढता। ऋषिरुवाच ज्ञानमस्ति समस्तस्य जन्तुर्विषयगोचरे विषयस्य महाभाग याति चैवं पृथक् पृथक् दिवन्धः परिणा केचिद्रात्रा बन्धास्तथा परे केचिद्दिवा तथा रात्रौ प्राणिनस्तुल्यदृष्टय ज्ञानिनो मनुजा सत्यं किं तु तेन हि केवलं यतो हि ज्ञानिनः सर्वे पशुपक्षी मृगादयः ज्ञानं च तन्मनुष्याणां यत्तेषां मृगपक्षिणां मनुष्याणां च यत्तेषां तुल्यमन्यतथोभयोः ज्ञानेऽपि सति पश्यैतान् पतङ्गाच्छावतञ्चुषु कणमोक्षते तान् मोहात् पीड्यमानानपि क्षुधा मानुषा मनुजा व्याघ्रसविलासः सुतान् प्रति लोभात् प्रत्युपकाराय नन्वेतान् किं न पश्यसि तथापि ममता वर्ते मोहागर्ते निपातितः महामाया प्रभावेण संसारस्थितिकारिण तन्नात्र विस्मयकार्यो योगनिद्रा जगत्पतेः महामाया हरश्चैषा तया समोहते जगद् ज्ञानिनामपि चेतांसि देवी भगवती हि सा बलदा कृश्यमोहाय महामाया प्रयच्छति तया विसृज्यते विश्वं जगदेतत्चराचरं सैषा प्रसन्न वरदा नृणां भवति मुक्तये सा विद्या परमा मुक्तिर्हेतुर्भूता सनातनी संसारबन्धहेतुस्त सैव सर्वेश्वरेश्वरी। राजोवाच भगवान् का हि सा देवी महामायति अहं भवान् ब्रवीति कथमुत्पन्ना सा कर्मा ह्यास्य किं द्विज यत्प्रभावा च सा देवी यत्स्वरूपा यद्भावा तत्सर्वं श्रोतुमिच्छामि तत्तु ब्रह्मविदाम्बरः। ऋषिरुवाच नित्यवास सा जगन्मूर्तिस्त्वया सर्वमिदं ततं तथापि तत्समुत्पत्तिर्बहुधा श्रूयतां मम देवानां कार्यसिद्ध्यर्थ माभिर्भवति सा यदा उत्पन्नेति तदा लोके सा नित्याप्यभिधीयते योगनिद्रं तदा विष्णुर्जगत्यत्कारणविकृते आस्त्रियस्य समवदत् कल्पान्ते भगवान् प्रभुः तदा द्वावसुरौ घोरौ विख्यातौ मधुकैटवौ विष्णुकर्णमलद्भूतौ हन्तुं ब्राह्मणमुद्यतौ स नाभिकमले विष्णुः स्थितो ब्रह्म प्रजापतिः दृष्ट्वा त्वावासुरौ चोग्रौ प्रसुतं च जनार्दनं तुष्ट्वा वयोगनिद्रान्ता मेकाग्रहृदयस्थित विबोधनार्थाय हरेर्हरिन्यत्र कृतालयां विश्वेश्वरीं जगद्धात्रीं स्थितिसंहारकारिणीं
निद्रां भगवतीं विष्णु रतुलां तेजसः प्रभुः। ब्रह्मोवाच, त्वं स्वाहा, त्वं स्वधा, त्वं हि वसत्कारः स्वरात्मिका, सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता, अर्धमात्रस्थिता नित्या यनुचार्यः विशेषतः। त्वमेव सन्ध्यसावित्री, त्वं देवी जननी परः। त्वयेतत् धारिते विश्वं, त्वयेतत् सृजते जगत्, त्वयेतत् पाल्यते देवी, त्वमस्यन्त्यतः सर्वदा। विशिष्टवशिष्यरूपा, त्वं स्थितिरूपा च पालने, तथा संहृतिरूपान्ते जगतोऽस्य जगन्मये। महाविद्या, महामाया, महामेधा, महास्मृतिः, महामोहा च भवति महादेवी महासुरी। प्रकृतिस्त्वं च सर्वस्य गुणत्रय विभाविनी, कालरात्रि महारात्रि मोहरात्रि सदारुण। त्वं श्रीस्त्वमीश्वरी, त्वं ह्रीस्, त्वं बुद्धिर्बोधलक्षण। लज्जा पुष्टिस्तदा तुष्टि, त्वं शान्ति शान्तिरेव च। खड्गिनी सुलिनी, घोरा गदिनी चरणी, तथा शङ्खिनी चाविनी, बाण भुषुण्डी परिघायुधा। सौम्य सौम्यतरा शेष, सौम्यभ्यत्वति सुन्दरी, परापराणं परमा, त्वमेव परमेश्वरी। यस्य किञ्चित् क्वचित् वस्तु सदसद्वाखिलात्मिके, तस्य सर्वशेया सति सा त्वं किं स्तूयसे तदा। यया त्वया जगत् स्रष्टा, जगत् पात्यति यो जगत्। स्वपि निद्रावसं नीतः, कस्त्वं स्तोतुमीहेश्वरः। विष्णु शरीर ग्रहणमहमीशान एव च, कारितास्ते यतस्तत्त्वं, कस्त्वस्तु शक्तिमान् भवेत्। सा त्वमित्थ प्रभावस्वै रुदारिर्देवी संस्तुता। मोहयतौ दुरा धर्षा, वसुरौ मधुकैटभौ। प्रभो त्वं च जगत्स्वामी, नियता मचुतो लघु। बोधसकृता मस्य हन्तुमेतौ महासुरौ। ऋषिरुवाच, एवं स्तुता तदा देवी तामसी तत्र वेदसा। विष्णोः प्रबोधनार्थाय निहन्तुं मधुकैटभौ। नेत्रस्य नासिका, बाहु, हृदयेभ्यस्तथो रसः। निर्गम्य दर्शने तस्थो ब्राह्मणो व्यक्तजन्मनः। उत्तस्थौ च जगन्नाथस्त्वया मुक्तो जनार्दन। हे कार्णवे हि शयनात्, ततः स ददृशे ततौ मधुकैटभौ। दरात्मान वतिव्रीय पराक्रमौ, क्रोधरक्तेक्षणा वक्तुं ब्राह्मणं जनितोद्वमौ। समुत्थाय ततस्ताभ्यं यूदे भगवान् हरिः। पञ्चवस्त्रसहस्राणि बाहुप्रहरणो विभुः। ताभाप्यति बलोन्मत्तो महामाया विमोहितौ। उक्तवन्तो वरस्मत्तो ब्रियतामति केशवं। श्रीभगवानुवाच, भवेता मध्ये मे तुष्टौ मम बद्यान् भुभावपि, किमन्येन वरेणात्र यथावद्धिमृतं मम। ऋषिरुवाच, वञ्चिताभ्यामिति तदा सर्वमापोमयं जगत्। विलोकं ताप्यं गदितो भगवान् कमलेक्षणः। आवां जहिर्यत्रोर्वि सलिलेन परिप्लुता। ऋषिरुवाच, तत्त्युक्ता भगवता शङ्खचक्रगदाभृता, कृत्वा चक्रेण वैच्छिन्ने जघने शिरसि तयोः। एवमेषा समुत्पन्ना ब्राह्मणा संस्तुता स्वयं। प्रभावमस्य देव्यस्तु, भूयः श्रेणु वदामि ते। अयम् ॐ श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये मधुकैटव नाम प्रथमोत्सव। ओम श्री दुर्गायै नमः। यदि हातमा पुष्प लिनुभएको थियो भने त्यो पुष्प माताजीलाई अर्पण गरिदिनु होला, र द्वितीय अध्यायका लागि फेरि फुल लिएर हात जोड्नु होला। यसै गरी हजुरहरूले 13 अध्यायसम्म गर्न सक्नुहुनेछ। ओम द्वितीयोत्सव विनियोगः, हातमा जल लिनु होला। ओम मध्यम चरित्रस्य विष्णु ऋषिः, महालक्ष्मीर्देवता, उष्णिक्छन्दः, शाकम्भरी शक्तिः, दुर्गाबीजं, वायुस्तत्त्वं, यजुर्वेदः स्वरूपं, श्रीमहालक्ष्मीतीर्थं, मध्यमचरित्रजपे विनियोगः। जल अगाडि छोडिदिनुहोस्, अब फुल लिएर फेरि ध्यान गर्नुहोस् द्वितीयोत्सवका लागि। ध्यानम् ॐ अक्षस्त्रपरशं गदेशुकुलिशं, पद्मं धनुष्कुण्डिकां, दण्डं शक्तिमसिं च चर्मजलजं, घण्टां सुराभाजनं, शूलं पाशसुदर्शने च दधतीं, हस्तैः प्रसन्नाननां, सेवे सैरिव मर्दिनीमिह महालक्ष्मीं सरोजस्थिताम्। ॐ ह्रीं ऋषिरुवाच, देवासुरमवद्युद्धं पूर्णमब्धशतं पुरा, महिषेसुरणाधीपे देवानां च पुरन्दरे। तत्रासुरैर्महाव्रीयैर्देवसैन्यं पराजितं, जित्वा च सकलान् देवान् निद्रोभुन्महिषासुरः। तथा पराजिता देवा पद्मयोनिं प्रजापतिं पुरस्कृत्य गदास्तत्र यत्रेष गरुडध्वजौ। यथावृतं तयस्तद्वन् महिषासुरचेष्टितं, दृदशा कथयामासुर्देवाभिभवविस्तरं। सूर्येन्द्राग्ने निलेन्दूनां, यमस्य वरुणस्य च,
अन्येषां चाधिकारं स स्वयमेवाधितिष्ठति। स्वर्गान् निरकृतः सर्वे तेन देवगणा भुवि विचरन्ति यथा मर्त्या महिषेण दुरात्मना। यतद्वः कथितं सर्वमवरारिविचेष्टितं शरणं वा प्रपन्नास्मो वदस्तस्य विचिन्यताम्। इत्थं निशम्य देवानां वतांसि मधुसूदनः साकार कोपं शुम्भश्च भ्रिकुटिकुटिलाननौ। ततोऽतिकोपपूर्णस्य चक्रिणो वदनात् ततः निःसकामं महत्तेजो ब्राह्मणः शङ्करस्य च। अन्येषां चैव देवानां सकरादीनां शरीरतः निर्गतं स महत्तेजस्तैचक्यं समगच्छत। अतीव तेजसः कूटं ज्वलन्तमिव पर्वतं ददृशुस्ते सुरास्तत्र ज्वालभ्यात्ता दिगन्तरम्। अतुलं तत्र तत्तेजः सर्वदेवशरीरजम् एकस्थं तद् भून्नारी व्याप्तलोकत्रयं ति स। एतभुत्सां भवं तेजस्तेन जायत सन्मुखं यमेन स भवन् केशा बहवो विष्णुतेजसा। सौम्येन तनयोर्युग्मं मध्यं चैन्द्रेण चाभवत् वरुणेन च जङ्गूरुनीतं वस्तेजसा भुवः। ब्राह्मणस्तेजसा पादौ तदङ्गुल्योर्कतेजसा वसूनां च करागुल्यः कौरवेण च नासिका। तस्य सुदन्तसम्भूता प्राजापत्येन तेजसा नयनत्रयं जज्ञे तथा पावकतेजसा। भ्रुवौ च सन्धयोस्तेजः श्रवणावनिलस्य च। अन्येषां चैव देवानां समवस्तेजसा शिवा। ततः समस्तदेवानां तेजोराशि समुद्भवां तां विलोक्य मुदं प्रापुरमरा महिषार्दितः। सुलं सुलाद् विनिष्कृत्य ददौ तस्य पिनाकधृक् चक्रं च दत्तवान् कृष्णः समुत्पाद्य स्वचक्रतः। शङ्कर्षवर्णं शक्तिं ददौ तस्य हुतासनः। मारुतो दत्तवांश्चापं वारुणपूर्णे तथे सुधि। वज्रमिन्द्र समुत्पाद्य कुलिशादमराधिपः ददौ तस्य सहस्राशो। घण्टामैरावतात् गजात् कालदण्डोद्यमो दण्डं पाशं चाम्बूर्पतिर्ददौ। प्रजापतिश्चाक्षमालां ददौ ब्रह्माकमण्डलुम्। समस्तरोमकोपेषु निजरश्मिन् दिवाकरः। कालसततवान् खड्गं तस्य धर्म च निर्मलं शिरोदश्चामलं हारमजरे च तथाम्बरे। चूडामणिं तथा दिव्यं कुण्डले कटकानि च अर्धचन्द्रं तथा शुभ्रं केयूरान् सर्वबाहुषु। नुपुरो विमलो तद्वत् ग्रवेयकमनुत्तमम् अङ्गुलीयकरत्नानि समस्तस्वाङ्गुलिषु च। विश्वकर्मा ददौ तस्य परशुं चाति निर्मलम्। अस्त्राण्यनेकरूपाणि तथा वेद्यं च दंशनम्। अम्लान पङ्कजां मालं शिरस्युरसि चापरम्। अत दज्जलधिस्तस्यै पङ्कजं चाति शोभनम्। हिमवान् वाहनं सिंहं रत्नानि विविधानि च। ददाव शून्यं सुरया पानपात्रं धनाधिपः। शेषस्य सर्वनागेशो महामणि विभूषितम्। नागाहारं ददौ तस्यै धत्ते च पृथिवीमिमाम्। अन्यैरपि सुरैर्देवी भूषणैरायुधैस्तथा सम्मानिता ननाद्वच्चैः साट्टहासं मुहुर्मुहुः। तस्य नादेन घोरेण कृष्णामापूरितं नवः। अमायताति महता प्रतिशब्दो महान् अभूत्। सुक्ष्मुः सकला लोका समुद्राश्च सकम्पिरे। जयेति देवस्य मुदा सामुचुः सिंहवाहिनीं। तुष्टुगुरुमुनयश्चैनां भक्तिनम्रात्ममूर्तयः। दृष्ट्वा समस्तसंशुद्धं त्रैलोक्यममरारयः। सन्नद्धाखिलसंन्यास्ते समुत्तस्थु रुदायुधः। आकिमे तदिति क्रोधा धावास्य महिषासुरः। अव्यधावत तं शब्दमशेषहीरसुरैर्वृतः। सदसत ततो देवीं ध्याप्तलोकत्रयत्तिसा। पादाक्रान्त्या नत भुवं किरीटो लिखिताम्बरां। शोभिता शेषपातालां धनुर्ज्यानी स्वनेन तां। दिशो भुजसहस्रेण समन्ताव्यात संस्थितां। ततः प्रवृतये युद्धं त्वया देव्या सुराद्भिषाम्। शस्त्रास्त्रैर्बहुधा मुक्तैरादिपीतदिगन्तरं। महिषासुरसेनानिश्चिक्षुराख्यो महासुरः। युधे चामरश्चान्यैश्चतुरङ्गबलान्वितः। रथानामयितये षड्भिः रुद्रग्राख्यो महासुरः। अयुध्यतायुतानां च सहस्रेण महाहनुः। पञ्चाशद्भिश्च नियुतैर्रसिलोमा महासुरः। अयुतानां शतैः षड्भिर्बास्कुलो युधे रणे। गजवाजी सहस्रौघै रनेकैः परिवारितः। ऋतो रथानां कोट्या च युद्धे तस्मिन्न युध्यत। बिडलाख्यो युतानां च पञ्चाशद्भिरथायुतैः। युधे संयुगे तत्र रथानां परिवारितः। अन्ये च तत्र युतसो रथनागहैर्वृतः।
युदुः संगे देव्या सह तत्र महासुरः कोटिकोटि सहस्रैस्तु रथानां दन्तिनां तथा घायानां च वृतो युद्धे तत्राभुन् महिषासुरः तोमरैर्भिन्दिपालैः सशक्तिभिर्मुसलैस्तथा युदुः संगे देव्या खड्गैः परशुपट्टिसहि केचित् शिशुशक्ति केचित् पाशांस्तथा परे देवीं खड्गप्रहारैस्तु तेमां हन्तुं प्रचक्रमुः सापि देवी ततस्तानि शस्त्रनिष्ठानि चण्डिका लीलयैव परिच्छेद निजशस्त्रास्त्रवर्षिणी अनायस्तानना देवी स्तूयमाना सुरर्षिभिः मुवचासुरदेहेषु शस्त्रनिष्ठान्निचेश्वरी स्वपि क्रुद्धो धूतशटो देव्यवाहनकेसरी सजारसुरसैन्येषु वनेष्वेष्वाहुदासनः निशस्वान्मुचे यश्च युध्यमाना रणिम्बिका त एव सद्य सम्भूता गणः शतसहस्रशः युधुस्ते परशुभिः भिन्दिपाला सिपट्टिसहि नाशयन्त्यो सुरगणान् देवी शक्त्युपवं हृतः अबाधयन्त पट्टाहन् गणा शङ्खस्तथा परे मृदङ्गाश्च तथैवान्ये तस्मिन् युद्धमहोत्सवे ततो देवी त्रिशूलेन गदया शक्तिभिष्टिभिः खड्गा देवीश्च शतसो निजघान् महासुरान् पातयामास दैवन्यन् घण्टा स्वन विमोहितान् असुरान् भुवि पाशेन बध्य चान्यानकर्षयेत् केचित् विधा कृतास्तीक्ष्णैः खड्गपातैस्तथा परे विपोथिता निपातेन गदया भुवि शेरते विमुश्च केचिद्धिरं मुसलेन भृशंहतः केचिन्निपातिता भूम भिन्नः शूलिन वत्सि निरन्तरः सुरोघेण कृता केचित् दृढाजिरे सेनानुकारिणः प्राणस्मुमुतस्त्रीर्दशार्दनः केषाञ्चिद् बहवश्छिन्नग्रीवास्तथा परे श्रीरांसि पितुरन्येषा मन्यमध्ये विदारितः विच्छिन्नजङ्घस्वपरे पितृभ्यां महासुरः एकवाह चिचरणा केचिद्देवा द्विधा कृतः छिन्नेऽपि चान्ये शिरसि पतिता पुनरुत्थिता कवन्दायुधुर्देव्या गृहीता परमायुधः न निर्तुश्चापरे तत्र युद्धे तुर्यलयाश्रितः कवन्दाच्छिन्नशिरसः खड्गशक्तिष्टिपाणयः तिष्ठतिष्ठेति भासन्तो देवी मन्ये महासुरः पातितैः रथनागैश्वै रसुरैश्च वसुन्धरा अगम्य सावत्तत्र यत्र भूत्सामहारणः सुडितौघा महानद्य सद्यस्तत्र प्रसुक्षुभुः मदे चासुरसैन्यस्य वारणासुरवाजिनां क्षणेन तन्महासैन्य मसुराणां दशाम्बिकां निन्नेच्छयं तथा वह्निस्त्रीण दारुणमाशयं सच सिंहो महानाद मृषिजन्धूतकेसरः शरीरे विमरारीणा मसुनीव विचिन्वति देव्या गणैः सतस्तत्र कृतं युद्धं महासुरैः एथैषां तुतसुरदेवाः पुष्पवृष्टिमुचो दिवि ॐ श्री मार्कण्डेयपुराणे सार्वणिक मन्वन्तरे देवी महात्म्ये महिषासुरसैन्य नाम द्वितीयोत्सव श्री दुर्गायै नमः दुर्गा भवानी को जय। अथ तृतीयोत्सव सबैले फुलेर हात जोड्नुहोला ध्यानम ओम उद्यत भानु सहस्र कान्ति मरुण क्षमां शिरो मालिकां रक्तालिप्त वयोधरां जपवटीं विद्यामभीतिं वरं हस्ताब्जैर् दधतीं त्रिनेत्र विलसत् वक्त्रारविन्द श्रियं देवीं बद्धहिमांसरत्नमुकुटां वन्दे रविन्दास्थिताम् ॐ ऋषिर्वाच निहन्यमानं तत्सैन्यमवलोक्य महासुरः सिनानि शिश्रः कोपात् ययो यद्यौ मभाम्बिकां स देवीं सर्ववर्षेण भवर्षं समरेश्वरः तथा मेरुग्ने शृङ्गं त्वयवर्षेण त्वयदः तस्य चित्वा ततो देवी लीलयैव शरत्करान् जगानन्दगान् बाणैर्यन्तारं जैव वाजिना शिक्षेद च धनुः सद्यो ध्वजं चादि समुच्छितं विवाद जैव गात्रेषु छिन्नधन्व नमासुगैः सच्छिन्नधन्व विरथो हदासो हतसारथि अव्यधावततां देवी खड्गचर्म धरो सुरः सिंहमाहते खड्गेन तेषधारेण मूर्धनि आजघान भुजे सव्य देवीमप्याति वेगवान् तस्य खड्गभुजं प्राप्य पफाल नृपनन्दन तज जग्रह शूलं च कोपा दरुणलोचन चितिततस्तत्रुभद्रकाल्य महासुरः ज्वाजल्यमानं तेजोभिरवबिम्बमिमम्बरात् दृष्ट्वा तदापतच्छूलं देवी शूलम् अमुञ्चत तत्शूलं सतसा तेन नीतं स च महासुरः हते तस्मिन् महाव्रीय महिषस्य समुपतौ आजगाम गजारोणश्चावरस्त्री दशार्दनः
सोपिशक्ति मुमोचाथ देवस्था मम्बिका द्रुतम ओंकार विहताम भूमं पातयामास निष्प्रभाम भाग्नाम शक्ति निपतितां दृष्ट्वा क्रोध समन्वितः चिक्षेप चामरः शूलं बाणस्तद विच्छाच्छिनत् तत सिंह समुत्पत्य गजगुमान्तरे स्थित बाहुयुद्धेन युधे तेनोच्चै स्त्री दसारिण युध्यमानो ततस्तौ तु तस्मन्नागन् महिं गतौ योधातेति संरब्धौ प्रहारैरति दारुणैः ततो वेगात् समुत्पत्य निपत्य च मृगारिण कर प्रहारेण शिरश्चामरस्य पृथक्कृतम् उदगसरणे देव्या शिलावृक्षादिभिर्हतः दन्तमुष्टिस्थलश्चैव करालाश्च निपातितः देवी क्रुद्धा गदा पातृचूर्णयामास शोद्धतम् भास्कलम् हिन्दीपालेन बाणिस्ताम्रम् तथान्धकम् उग्रस्य मुग्रवीर्यम् च तथैव च महाहनम् त्रिनेता च त्रिशूलेन जघान परमेश्वरी बीडस्य सिनाकायात् पातयामास वै शिरः दुर्धरम् द्रुमुखम् शोभो शरनिर्नियमक्षयम् एवं समिष्यमाणे तु स्वसैन्य महिषासुरः महिषेण स्वरूपेण त्रासयामास तान् गणान् कांश्चित् तुंड प्रहारेण क्रूरक्षेपैस्तथा परान् लांगुलान् ताडितान् सान्यान् शृङ्गाभ्यां च विदारितान् वेगेन कांश्चिता परान् नादेन भ्रमणेन च निश्वास पवने नान्यान् पातयामास भूतले निपात्य प्रथमा नीक मव्यधावत सोऽसुरः सिंहं हन्तुं महादेव्यां कोपं चक्रे ततोऽम्बिकां सोऽपि कोपन् महाभ्रियं क्रूरशुण्डमहीतलः शृङ्गाभ्यां प्रवदानुच्चांश्चिक्षेप च ननाद च वेगभ्रमणभिक्षुण्णा महितस्य वैश्रियत लाङ्गुलेनाहतस्ताब्धी प्लावयामास सर्वतः धूतशृङ्गविभिन्नाश्च खण्डं खण्डं ययुर्घनः श्वासनीलास्ता शतशो निपेतुरुग्नवशोचलः इति क्रोधसमाज्ञात मापतन्तं महासुरं दृष्ट्वा सा चण्डिका कोपं तद्वदाय तदाकरो सा चित्वा तस्य वैपासं तं बबन्ध महासुरं तत्याज महिषीं रूपं सोऽपि बद्धो महामृधे ततः सिंहो भवत् सद्यो यावत् तस्याम्बिका शिरः छिनति तावत् पुरुषः खड्गपाणिरदृश्यत तत एवासु पुरुषं देवी चिच्छेदसायकैः थं खड्गशर्मणा सार्धं ततसो भून्महागजः करेण च महासिंह तं च कर्ष जगर्ज च कर्षस्तस्तु करं देवी खड्गेन निरकिन्तत ततो महासुरो भूयो महिषं वपुरास्थित तथैव क्षोभयामास त्रैलोक्यं सचराचरं ततः क्रुद्ध जगन्माता चण्डिका पानमुत्तमं पपौ पुनः पुनश्चैव जहासारुणलोचन ननर्द चासुरासोऽपि बलव्रिय मदोद्धतः विषाडाभ्यां च चिक्षेप चण्डिकां प्रतिभूधरं सा च तान् प्रहितांस्तेन तृणयन्ति शरत्करैः उवाच तं मदोद्धूत मुखरागाकुलाक्षरम् देवी उवाच गज गर्ज क्षण मूढ मधु यावत् पिबाम्यहं मया त्वयि हते त्रैव गर्जिष्यन्त्यासु देवताः ऋषिर्वाच एवमुक्ता समुत्पत्य सारुणातं महासुरं पादेनाक्रम्य कण्ठे च शूलेनैन मताडयेत् ततः स्वपि पदाक्रान्तस्त्वया निजमुखात् ततः अर्धनिष्क्रान्त एवासीत् देव्यव्रियेण संवृतः अर्धनिष्क्रान्त एवासु युध्यमानो महासुरः त्वया महासिना देव्या शिरच्छिन्मा निपातितः ततो हा कृतं सर्वं दैत्यसैन्यं ननासतत् प्रहर्षं च परं जग्मुः सकला देवतागणः तुष्टुवंस्तां सुरा देवीं सदिबेर्महर्षिभिः जगुर्गन्धर्वपतयो ननिर्तुश्चाप्सरो गणः ॐ श्री मार्कण्ड्यपुराणे श्रावणिकमन्तरे देवी महात्म्ये महिषासुरनाम तृतीयोत्सव श्री दुर्गायै नमः दुर्गा भवानी को जय अथ चतुर्थोत्सवः ॐ काला भ्रं भ्रं कटाक्षैररिकुलभयदां मौलिबद्धेन्दुरेखां शङ्खं चक्रं कृपाणं त्रिशिखमपि करैरुद्वहन्तीं त्रिनेत्रां सिंहस्कन्धाधिरूणां त्रिभुवनमखिलं तेजसा पूरयन्तीं ध्यायेद्दुर्गां जयाख्यां त्रिदश परिवृतां सेवितां सिद्धिकामयी ॐ ऋषिर्वाच सक्रादय सुरगणा निहतेति व्रीय तस्मिन् दुरात्मनिर्सुरारिवले च देव्य तां तुष्टुभो प्रणति नम्र शिरोधरां सा वाग्मी प्रहर्ष पुलकोद्गमचारुदेह देव्यायया ततमिदं जगदात्मशक्त्या
निशेष देवगण शक्ति समूह मूर्त्या तामंबिका अखिल देव महर्षि पूज्यम भक्त्या नतास्म विदधातु सुगानिशानः यस्यः प्रभावमतुलं भगवान् अनन्तो ब्रह्मा हरस नहि भक्तमलं बलं च सा चण्डिका अखिल जगत् परिपालनाय नाशाय चाशुभ भयस्य मतिं करोतु या श्रीः स्वयं सुकृतिनां भावनेश्व लक्ष्मीः पापात्मनां कृतधियां हृदयेषु बुद्धिः श्रद्धा सतां कुलजन प्रभवस्य लज्जा तां त्वं नतास्म परिपालय देवि विश्वं किं वर्णयाम तव रूपमचिन्त्यमेतत् किं चातिवीर्यमसुरक्षयकारि भूरि किं चाहवेषु चरितानि तवाद्भुतानि सर्वेषु देव्यसुरदेवगणादिकेषु हेतुः समस्तजगतां त्रिगुणापि दोषैर् न ज्ञायसे हरिहरादिभिरप्यपारा सर्वाश्रयाखिलमिदं जगदंशभूत मव्याकृता हि परमा प्रकृतिस्तमाद्या यस्यः समस्तसुरता समुदीरणेन तृतिं प्रयाति सकलेषु मखेषु देवी स्वाहा शिवै पितृगणस्य सदृत्तिहेतुर्रुच्यते तमत एव जनैः स्वधा च या मुक्तिहेतुरविचिन्त्य महाव्रता त्वा मव्यस्यसे सुनीयतेन्द्रियतत्त्वसारैः मत्स्यार्थिभिर्मुनिभिरस्तसमस्तदोषैर्विद्याशिषा भगवती परमा हि देवी शब्दात्मिका सुमिभल्लार्क्यजुषां निदान मुद्गीतरम्यपदपाठवतां च साम्नां देवी त्रयी भगवती भवभावनाय वार्ता च सर्वजगतां परमान्त्रिहन्त्री मेधासि देवी विविधाखिलशास्त्रसारा दुर्गासि दुर्गभवसागरनौकसङ्गा श्रीकैटभारी हृदयैककृताधिवासा गौरी त्वमेव शशिमौलिकृता प्रतिष्ठा ईशसहसामवलं परिपूर्णचन्द्रं बिम्बानुकारिकनकोत्तमकान्तिकान्तम् अद्यद्भुतं प्रहितमात्तरुषा तथापि वक्रं विलोक्य सहसा महिषासुरेण दृष्ट्वा तु देवी कुपितं भ्रुकुटीकरालमुद्यशशाङ्कसदृशसवियेन्न सद्यः प्राणं मोमोष महिषस्तदतीव चित्रं कैर्दृभ्यते हि कवितान्तकदर्शनेन देवी प्रसीद परमा भवती भवाय सद्यो विनाशयसि कोपवती कुलानि विज्ञातमेतदधुनैव यतस्तमेतन् नीतं बलं सुविपुलं महिषासुरस्य ते सम्मता जनपदेषु धनानि तेषां तेषां यशांसि न च सीदति धर्मवर्गः धान्यास्त एव निवृतात्म वृत्त्यदारा येषां सदाभ्युदयता भवती प्रसन्ना धर्माणि देवि सकलानि सदैव कर्माण्यन्याद्रितं प्रतिदिनं सुकृतिं करोति स्वर्गं प्रयाति च ततो भवती प्रसादा लोकत्रयेऽपि फलदा ननु देवि तेन दुर्गे स्मृता हर्षि भीतिमशेषजन्तुः स्वस्थैः स्मृता मतिमतीव शुभं ददासि दारिद्र्यदुःखभयहरणिका त्वदन्या सर्वोपकारकरणाय सदार्धचित्ता यविर्हतिर्जगुदुपैति सुखं तथैते कुर्वन्तु नाम नरकाय शिराय पापं सङ्ग्राममृतुमधिगम्य दिवं प्रयान्तु मत्वेति न्यूनमहितान्मिनिहंसि देवि दृष्टेव किं नु भवति प्रकरोति भस्म सर्वासुरा नरिषु यत् प्रहिणोऽसि शस्त्रं लोकं प्रयान्ति रिपवोऽपि हि शस्त्रपूता इत्थं मतिर्भवति ते स्वपि तेति साध्वी खड्ग प्रभा निकर विस्फुरणैस्तथोग्रै शूलाग्रकान्तिनिवहेन दृशोऽसुराणां यन्नागता विलयमांसु मदिन्दुखण्ड योग्यानं तव विलोकयतां तदेतत् दुर्वृत्तवृत्तसमनं तव देवि शीलं रूपं तथैतथ विचिन्त्यमतुल्यमन्यैः ब्रियं च हन्त्रिहृतदेव पराक्रमाणां वैरेष्वभि प्रकटित इव दया तथेत्थम् केनोपमा भवतु तस्य पराक्रमस्य रूपं च शत्रुभयकारी तिहारी पुत्र चित्ते कृपा समरनिष्ठुरतां च दृष्टा त्वय्येव देवि वरदे भुवनत्रयेऽपि त्रैलोक्यमेतदखिलं रिपुनाशनेन त्रातं त्वया समरमूर्धनितेऽपि हत्वा मस्माकमुन्मदसुरारे भवं नमस्ते सुलेनो पायिनो देवी पायि खड्गेन चाम्बिके कण्ठस्वनेन न पायी चपज्ञानी स्वनेन च प्राच्यं रक्ष्यं प्रतिच्यं च चण्डिके रथदक्षिणे ब्राह्मणेनात्मशूलस्य उत्तराश्यां तथेश्वरी सौम्याने निरूपाणि त्रैलोक्यं विचरन्ति ते यानि तार्थ्यर्थघोराणि तैरस्वांस्तां तथा भुवं
खड्ग सुला गदा दिनी यानी शास्त्राणी ते मिके घर पल्लव संगिनी तैरस्मान रस सर्वतः ऋषि रुवाच एवं स्तुता सुर देव्य कुसुमैर मनोदोद भवै अर्चिता जगता धात्रीन तथा गंधानुलेपन ही भक्त्या समस्त तीर्थशैल दिव्य धूपस्थ धूपिता प्रहा प्रसाद सुमुखी समस्तान प्रणतान सुरान देवी वाच ब्रियतां तीर्थसा सर्वे यतस्मत्तो विवाचितं देवा उचुः भगवत्या कृतं सर्वं न किञ्चिदवशिष्यते यदयं निहता शत्रुरस्माकं महिषासुर यदि चापि वरो देयस्त्वयदस्माकं महेश्वरी संस्मृता संस्मृता त्वं नो हिंस्यतः परमापदः यस्य मर्त्यस्तवैरेभिः त्वां तोष्यत्यमलानने तस्य वित्तर्दि विभवैर्धनदारादि सम्पदां वृद्धयस्मा प्रसन्ना त्वं भवेथाः सर्वदाम्बिके ऋषिर्वाच इति प्रसादिता देवैर्जगतोऽर्थे तथात्मनः तथद्युक्त्वा भद्रकाली भगवान्तर्हिता नृप इत्येत कथितं भूप सम्भूता सा यथा पुरा देवी देवशरीरेभ्यो जगत्त्रयहितैषिणी पुनश्च गौरीदेहस्य समुद्भूता यथा भवत् बदाय दुष्टदैत्यानां तथा शुम्भनिशुम्भयोः रक्षणाय च लोकानां देवानामुपकारिणी तच्छिणस्वमया ख्यातं यथावत् कथयामि ते ह्रीं ओं श्री मार्कण्डेयपुराणे श्रावणिकमन्वन्तरे देवी महात्म्ये सक्रादिस्तुतिर्नाम चतुर्थोत्सव श्री दुर्गायै नमः। अथ पञ्चमोत्सव आत्मजल लिनुस् ओम। अस्य श्री उत्तर चरित्रस्य रुद्र ऋषिः महासरस्वती देवता अनुष्ठुप छन्दः भीमा शक्तिः भ्रामरी बीजं सूर्यस्तत्त्वं सामवेदः स्वरूपं श्री महासरस्वती तृतीयार्थे उत्तर चरित्र पाठे विनियोगः। जल छोड़ दिनुस। ओम ध्यानम घंटा सुलहला निशंख मुसले चक्रम धनु सायकम हस्ताब्जर दधतीं घनांत विलसात चीतां सुतुल्य प्रभां गौरी देह समुद भवां त्रिजगता माधार भूतां महा पूर्वा मत्र सरस्वती मनुभजे सुंबादि दैत्यार्दिनी ओम क्लीं ऋषिरुवाच। कुलराज जोड़ी रखने वाला पुरा शुंभा मुनिशुभ्याभ्याम मसुराभ्याम सतीपतेः त्रैलोक्यम यज्ञ भागस्थ हृदा बोध बलाश्रयात तावेव श्रेतां तद्वदधिकारंत हिंदवं कौबेरमथ यम्यं च चक्राते वरुणस्य च तावेव पवनद्धिं च चक्रतुर्वन्निकर्म च ततो देवा विनिर्धूता भ्रष्टराज्यः पराजितः हृदाधिकारस्त्रिदशास्ताभ्यं सर्वे निराकृतः महासुराभ्यं तां देवी सस्वरन्त्य पराजितां त्वयास्माकम्बरो दत्तो यथा पत्सु स्मृताखिलः भवतां नाशयिष्यामि तत्क्षणात् परमापदः इति कृत्वा मतिं देव हिमवन्तं नगेश्वरम् जग्मस्तत्र ततो देवीं विष्णुमायं प्रतुष्टुभुः देवा उचुः नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नियतः प्रणतास्मतां रौद्रायै नमो नित्यायै गौरे धात्र्यै नमो नमः ज्योतस्नायै चेन्दुरूपिण्यै सुखायै सततं नमः कल्याण्यै प्रणतां वृद्ध्यै शुद्ध्यै कुर्मै नमो नमः नैऋत्ये भूभृतां लक्ष्मी सवर्णेते नमो नमः दुर्गायै दुर्गपारायै सारायै सर्वकारिण्यै ख्यात्यै तथैव कृष्णायै ध्रुमायै सततं नमः अतिसौम्याति रौद्रायै नतस्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै देव्यकृत्यै नमो नमः या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चेतनत्याभिधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु सुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता
नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। इन्द्रियाणामधिष्ठात्री भूतानां चाखिलेषु या भूतेषु सततं तस्यै द्यप्तिदेव्ये नमो नमः। स्थितिरूपेण या कृष्णमेतद्व्याप्या स्थिता जगत् नमस्तस्यै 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 नमो नमः। सुधासुरैर्पूर्वमविष्टसंश्रयात् तथा सुरेन्द्रेण दिनेषु सेविता करोतु सा नः शुभहेतुरीश्वरी शुभानि भद्राणि विहन्तु चापदः। या साम्प्रतं चोद्धत दैत्यतापितै रश्माभिरीशा च सुरैर्नमस्यते या च स्मृता तत्क्षणमेव हन्ति नः सर्वापदो भक्तिविनम्रमूर्तिभिः। ऋषिरुवाच एवं स्तुवादियुक्तानां देवानां तत्र पार्वती स्नातुमभ्ययौतो ये जाह्नव्या नृपनन्दन साब्रवितान् सुरान् शुभ्रुर्भवद्वी स्तूयतित्रका शरीरकोशस्तस्य समुद्भूता ब्रवीत्शिवा स्वत्रं ममैतत् क्रियते शुम्भ दैत्यनिराकृतैः देवैः समेतैः समेरे निशुम्भेन पराजितैः। साब्रवित्तान् सुरान् शुभ्रुर्भवद्भिः स्तूयतित्रका शरीरकोशा सतश्चास्य समुद्भूता ब्रवीत्शिवा स्तोत्रं ममैतत् क्रियते शुम्भदैत्यनिराकृतैः देवैः समेतैः समेरे निशुम्भेन पराजितैः देवैः समेतैः समरे निशुम्भेन पराजितैः। शरीरकोशाद्यस्तस्याः पार्वत्या निशिताम्बिका कौशिकीति समस्तेषु ततो लोकेषु गीयते तस्यां विनिर्गतायां तु कृष्णाभूत्सापि पार्वती कालिकेति समाख्यात हिमाचलकृताश्रया ततोऽम्बिकां परं रूपं बिभ्राणं सुमनोहरं ददर्श चण्डमुण्डश्च भृत्यो शुम्भनिशुम्भयोः। ताभ्यां शुम्भाय चाख्यात अतीव सुमनोहरा काप्यस्ते स्त्री महाराज भासयन्ति हिमाचलं नैव तादृक् क्वचिद् रूपं दृष्टं केनचिदुत्तमं ज्ञायतां काप्यसौ देवी गृह्यतां चासुरेश्वरं स्त्रीरत्नमति चार्वाङ्गी द्योतयन्ति दिवसत्पिशा सा तु तिष्ठन्ति तत्र तां भवान् द्रष्टुमर्हति। यानि रत्नानि मणयो गजास्वादीनि वै प्रभो त्रैलोके तु समस्तानि साम्प्रतं भ्रान्तिते गृहे ऐरावतं समानीतो गजरत्नं पुरन्दरात् पारिजातस्तरुश्चायं तथोवच्चैः श्रवाहयः। विमानं हंस संयुक्त मेततिष्ठति तेङ्गणे रत्नभूतमिहा नीतं यदा सिद्धे धसोद्भुतं निधिरे स महापद्मः समानितो धनेश्वरात् किञ्चल्किनी ददौ चाब्धिर्माला माम्लान पङ्कजान् सत्रं ते वारुणं गेहे काञ्चनास्त्राभितिष्ठति तथायं स्यन्दन वरो यपुरासीत् प्रजापतेः मृत्युरुक्रान्तिदा नाम शक्तिरीश त्वया हृता पाशशलिरराजस्य भ्रातुस्तव परिग्रहे निशुम्भस्यादिजातश्च समस्ता रत्नजातयः वह्निरपि ददौ तुभ्यं अग्निशौ शेषवाससि एवं दैतेन्द्ररत्नानि समस्तान्यहृतानि ते स्त्रीरत्नमेष कल्याणि त्वया कस्मान्न गृह्यते। ॐ ऋषिरुवाच निशुम्भेति वचः शुम्भ स तदा चण्डमुण्डयोः प्रेषयामास सुग्रीवं दूतं देव्यमहासुरम् इति चेति च वक्तव्य स गत्वा वचनान् मम तथा चाभ्येति सम्प्रीत्या तथा कार्यं त्वया लघु स तत्र गत्वा यत्रास्ते शैलुद्देशेति शोभने सा देवी तां ततः प्राह लक्ष्मणा मधुरया गिरा। दूतवाच देवी दैत्येश्वरः शुम्भस्त्रैलोक्ये परमेश्वरः दूतोऽहं प्रसिद्धस्तेन त्वत्सकाशमिहा गतः अभ्यहताज्ञ सर्वासु यः सदा देवयोनिषु निर्दिताखिल दैत्यारि स यदाह शृणुस्व तत् मम त्रैलोक्यमखिलं मम देवावसानुगः यज्ञभागा नहं सर्वा नुपश्नामि पृथक् पृथक् त्रैलोक्यं वररत्नानि मम वश्यान्यशेषतः
तथैव गजरत्नं च हत्वा देवेन्द्रवाहनं शिरोदमथनोद्भूत मस्वरत्नं ममामरैः उच्चैः श्रव ससंज्ञन्तं प्रणिपत्यं समर्पितं यानि चान्यानि देवेषु गन्धर्वेषु रगेषु च रत्नभूतानि भूतानि तानि मय्येव शोभने स्त्रीरत्नभूतां त्वां देवी लोके मन्यामहे वयं सत्त्वमासानुगागच्छ यतो रत्नभुजो वयं ममानुजावापि निशुम्भमुरविक्रमं भजतं सतलापाङ्गी रत्नभूतासि वह्यतः परमैश्वर्यमतुलं प्राप्स्यसे मत्परिग्रहात् एतद्बुद्ध्या समालोच्य मत्परिग्रहतां व्रज ऋषिरुवाच इत्युक्ता सा तदा देवी गम्भीरान्तस्मिता जगौ दुर्गा भगवती भद्रा येदं धार्यते जगत् देवी वाच सत्यमुक्तं त्वया नात्र मिथ्या किञ्चित् त्वयोदितं त्रैलोक्याधिपति शुम्भो निशुम्भश्चापि तादृशः किं त्वत्र यत् प्रतिज्ञातं मिथ्या तत् क्रियते कथं श्रेतामल्पबुद्धित्वात् प्रतिज्ञाया कृता पुरा यमां जयति सङ्ग्रामी यो मे दर्पं व्यपोहति यो मे प्रतिबलो लोके समे भर्ता भविष्यति तदा गच्छतु शुम्भोत्र निशुम्भवा महासुरः मां जित्वा किं चिरेणात्र पाणिं गृह्णातु मे लघु दूत उवाच अवलिप्तासि मैवं त्वं देवी ब्रूहि ममाग्रतः त्रैलोक्ये कः पुमान् तिष्ठेदग्रे शुम्भ निशुम्भयोः अन्येषामपि दैत्यानां सर्वदेवा न वै युधि तिष्ठन्ति सम्मुखे देवी किं पुनः स्त्री तमेकिका इन्द्राद्य सकला देवस्तथुरियसां न संयुगे शुम्भादीनां कथं तेषां स्त्री प्राप्स्यासि सम्मुखम् सात्वं गच्छं मयै वक्ता पार्श्वं शुम्भ निशुम्भयोः केशाकर्षण निर्धूत गौरवामा गमिष्यसि देव्युवाच एवमेतद्बलि शुम्भो निशुम्भश्चातिव्रीयवान् किं करोमि प्रतिज्ञामि यदा नालोचिता पुरा सत्वं गच्छ मयुक्तं ते यदेतत् सर्वमादृतः तदा चक्ष्वा सुरेन्द्राय स च युक्तं करोतु तत् ॐ श्री मार्कण्डेयपुराणे सावर्णिकी मन्वन्तरे देवी महात्म्ये देव्यदूतसंवादो नाम पञ्चमोत्सव श्री दुर्गायै नमः दुर्गा भगवती माता की जय पुष्पार्पण गरिदिनुहोस् ओम अथ षष्ठोत्सव सबैले फुलेर फेरि ध्यान गर्नुहोस् ध्यानम ओम नागाधीश्वर विष्टराम फणे फणोत्तम सोरु रत्नावली भास्वत देहलतां दिवाकर निभां नेत्रत्रयोद्भासितां माला कुंभ कपाल नीरजकरां चंद्रार्धचूडां परां सर्वज्ञेश्वर भैरवांक निलयां पद्मावतीं चिंतये ओम ऋषिरुवाच इत्याकरणे वचो देव्या सदूतो मर्षपूरितः समाचष्ट समागम्य दैत्यराजाय विस्तरा तस्य दूतस्य तद्वाक्य माकरण्या सुरराट ततः सक्रोधः प्रह दैत्याना मधिव धूम्रलोचन हे धूम्रलोचना सुत्वं स्वसैन्य परिवारितः तमानय बला दुष्टां केशाकर्षण विह्वलां तत्परित्राणदः कश्चित् यदि वो तिष्ठते परः सहन्तव्य मरो वापि यच्छु गन्धर्व एव वा ऋषिरुवाच तेनाज्ञप्तस्ततः शीघ्रं स दैत्योधूम्रलोचनः वृद्धसहस्राणाम् असुराणां द्रुतं ययौ सदृशतां ततो देवी तुहि नाचल संस्थितां जगदोच्चै प्रयाहीति मूलं शुम्भनिशुम्भयोः न चेत् प्रीत्याद्य भवति मद्भर्तारमुपश्यति ततो बलान्ययम्येष केशाकर्षणविह्वलाम् देवी उवाच दैत्येश्वरेण प्रहितो बलवान् बलसंवृतः बलान्नयसि मामेव तत किं ते करोम्यहं ऋषिरुवाच इत्युक्ता सोऽभ्यधावत्ता मसुरो धूम्रलोचनः हुङ्कारेणैव तं भस्म सा चकाराम्बिका ततः अथ क्रुद्धं महासैन्यम् असुराणां तथाम्बिका भवर्ष सायकैस्तीक्ष्णैस्तथा शक्ति परस्वतैः ततो धूतशठः गोपात् कृत्वा नादसुभैरवम् पपात असुरसेनायां सिंहो देव्या स्ववाहनः काश्चित्करप्रहारेण दैत्यानाशेन चापरान् आक्रम्य चाधरेण्यान् सजगान महासुरान् केशाचित् पाटयामास नखै पुष्टारि केसरी तथा तलप्रहारेण शिरांसि कृतवान् पृथक् विच्छिन्नबाहुशिरसः कृतस्तेन तथा परे पपौ च रुधिरं पुष्टाद्दन्यसां धूतकेसरः क्षणेन तदलं सर्वं स्वयं नीतं महात्मना तेन केसरिणा देव्या वाहनेनातिकोपना श्रुत्वा तमसुरौ देव्या निहतं धूम्रलोचनं बलं च सहितं कृत्स्नं देवी केसरिणा ततः चुगोपदैत्यधिपतिः शुम्भः पस्फुरिताधरः आज्ञापयामास चतौ चण्डमुण्डौ महासुरौ
हे चण्ड हे मुण्ड बलर बहुभिः परिवारितौ तत्र गच्छत गत्वा च सा समानीयतां लघु केशेष्वाकृष्य बद्ध्वा वा यदि वः संशयो युधिः तदा शेषयुधैः सर्वैरसुरैर्विनिहन्यताम् तस्यां हतायां दुष्टायां सिंहे च विनिपातिते शीघ्रमागम्यतां बद्ध्वा गृहीत्वा तामथाम्बिकाम्। ॐ श्री मार्कण्ड्यपुराणे सार्वणिकमन्वन्तरे देवी महात्म्ये शुम्भ निशुम्भ सेनानी धूम्रलोचन नाम षष्ठोत्सव श्री दुर्गायै नमः। अथ सप्तमोत्सव सबैले फुलेर हात जोड्नु। ॐ ध्यायेयं रत्नपीठे सुककलपठितं त्रेणवतीं श्यामलाङ्गीं न्यस्तैकाङ्घ्रिं सरोजे शशिशकलधरां वल्कलीं वादयन्तीं कौहाराबद्धमालां नियमितविलसत् चोलिकां रक्तवस्त्रां मातङ्गीं शङ्खपात्रां मधुरमधुमदां चित्रकोद्भासिभालां। ॐ ऋषिरुवाच आज्ञाताप्ते ततो दैत्यश्चण्डमुण्ड पुरोगमः चतुरङ्गबलोपेता ययुरभ्युत्यतायुधः ददृशुस्ते ततो देवी मिषद्धासां व्यवस्थितां सिंहस्योपरि शैलेन्द्र श्रृङ्गे महति काञ्चने ते दृशतं समादातु मुद्यमं चक्रोद्यतः आकृष्ट चापि सिधरास्तथान्ये तत्समीपगः ततः कोपं चकारोच्चैरम्बिकान्तानिरिन्प्रति रम्बिका ता नरीन् प्रति कोपेन सास्य वदनं निर्षवर्णमभूत् तदा भ्रिकुटीकुटिलास्तस्य ललाटफलकादृतं कालीकरालवदना विनिष्क्रान्ता सिपाशिनी विचित्रखटवाङ्गधरा नरमाला विभूषणा दीपीचर्मपरिधान शुष्कमांसाति भैरवा वदन अतिविस्तारवदना जिह्वालनभीषणा निमग्नारक्तनयना नादापूरितदिङ्मुखा सावेगेनाभिपतिता घातयन्ति महासुरं सैन्ये तत्र सुरारेण मभक्षयेत तद्बलं प्रश्निग्राह्या कुशग्राही योधघण्टा समान्वितान् समादायकहस्तेन मुखे चिक्षेपवारणान् तथैव योधं तुरगैरथं सारथिना सह निक्षिप्य वक्रे दशनैः सावर्यत्यन्ति भैरवम् एकं जग्राह केशेषु ग्रीवयामथ चापरं पादेनाक्रम्य चैवान्य मूरसान्यमपोथयेत् मुक्तानि च शस्त्राणि महस्त्राणि तथा सुरैः मुखेन जग्राहरुषा दशनैर्मर्थितान्यपि बलिनां तद्बलं सर्वमसुराणां दुरात्मनां मर्मदा वचयञ्चान्यान् नान्यश्चाताडयत्तथा असिना निहता केचित् केचित् खट्वाङ्गताडितः जग्मुर्विनाशमसुरा दन्ताग्राभिहतास्तथा क्षेणेन तद्बलं सर्वमसुराणां निपातितं दृष्ट्वा चण्डो विदुद्राव तां कालीमतिभीषणां सरवर्षैर्महाभीमैर्भीमाक्षीं तां महासुरः साधयामास चक्रैश्च मुण्डः क्षिप्तैः सहस्रशः तानि चक्राण्यनेकानि विषमानानि तन्मुखं बभूर्यथार्कबिम्बानि सबुहूनि घनोदरं ततो जाहा सा तिरुषा भीमं भैरवनादिनी गारीकरालवक्रान्तर्दुदुर्सदशनोज्ज्वला उत्थाय च महान् सिंहं देवी चण्डमधावत गृहीत्वा चास्य केशेषु शिरस्तेनासिनाच्छिनत् अथ मुण्डोऽव्यधावत्तं दृष्ट्वा चण्डं निपातितं तमप्यपातयद्भूमौ सा खड्गा विहतं रुषा हतशेषं ततः सैन्यं दृष्ट्वा चण्डं निपातितं मुण्डं च सुमहाब्रियं दिशो भेजे भयातुरं शिरश्चण्डस्य काली च गृहीत्वा मुण्डमेव च प्राह प्रचण्डहट्टहास मिश्रमभ्यत्य चण्डिकां मया तत्रात्रोपहृतौ चण्डमुण्डौ महापशु युद्धयज्ञे स्वयं शुम्भं निशुम्भं च हनिष्यसि। श्री ऋषिरुवाच तवानितौ ततो दृष्ट्वा चण्डमुण्डौ महासुरौ उवाच कालीं कल्याणीं ललितं चण्डिका वचः यस्माच्चण्डं च मुण्डं च गृहीत्वा त्वमुपागता चामुण्ड्यति ततो लोके ख्याता देवी भविष्यति। श्री मार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये चण्डमुण्ड नाम सप्तमोत्सव श्री दुर्गायै नमः। फेरि फुल्लेर हात जोड्नुहोस्। अथ अष्टमोत्सव श्री दुर्गायै नमः। ध्यानम् अरुणां तरुणातरङ्गिताक्षीं धृतपाशाकुशबाणचापहस्तां
अडिमादि विरावृतामयो खैर रह मित्तेव विभावये भवानी। ओम ऋषि उवाच चंडे च निहते दैत्ये मुंडे च विनिपातिते बहुलेषु च सैन्येषु सहितेष्वा सुरेश्वरः ततः कोपापराधीन चेतः शुम्भः प्रतापवान् उद्योगं सर्वसैन्यानां दैत्यानामादिदिदेशः अद्य सर्वबलैर्दैत्यः षडशीतिरुधायुधः कम्बूनां चतुराशीतिर्निर्यान्तु सबलैर्वृतः कोटिवीर्याणि पञ्चाश दसुराणां कुलानि वै शतं कुलानि द्रौमाणां निरक्षन्तु ममाज्ञया। कालकाद्रोहदा मौर्याः कालकेयस्तथा सुरः युद्धाय सद्य निर्यन्तु आज्ञाया त्वरिता मम इत्यज्ञाप्या सुरपतिः शुम्भो भैरवशासनः निर्जगाम महासैन्य सहस्रैर्बहुभिर्वृतः। आयन्तं चण्डिका दृष्ट्वा तत्सैन्यम् अतिभीषणं ज्वास्वानैः पुरयामास धरणी गगनान्तरं ततः सिंहो महानाद मातीव कृतवान् नृपः घण्टास्वनेन तन्नाद मम्बिका चोपबृंहेत् धनुर्ज्या सिंहघण्टानां नादपूरितविङ्मुखा निनादर्भीषणैः काली जिज्ञे विस्तारितानना तं निनादमुपसृत्य दैत्यसैन्यश्चतुर्दिशं देवी सिंहस्तथा काली सरोषैः परिवारितः। एतस्मिन्नन्तरे भूप विनाशाय सुरद्विषां भवायामरसिंहाना मतिव्रियबलान्वितः ब्रह्मेश गुह विष्णूनां तथेन्द्रस्य च शक्तयः शरीरेभ्यो विनिष्क्रम्य तद्रूपश्चण्डिकां ययुः। यस्य देवस्य यद्रूपं यथा भूषणवाहनं तद्देव हि तत्शक्तिरसुरान् युद्धमाययौ हंसयुक्तविमानाग्रे साक्षात् सूत्रकमण्डलुः। आयाता ब्राह्मणा शक्तिर्ब्राह्मणी सा विधीयते माहेश्वरी वृषारुणा त्रिशूला वरधारिणी महाहि बलया प्राप्ता चन्द्ररेखा विभूषणा कौमारी शक्तिहस्ता च मयूरवरवाहना युद्धमभ्याययो दैत्या नम्बिकां गुहरूपिणी तथैव वैष्णवी शक्तिर्गरुणोपरि संस्थिता शङ्खचक्रगदाश्राङ्ग खड्गहस्ताभ्युपाययो यज्ञवाराहमतुलं रूपं या बिभ्रतो हरेः शक्तिसप्याययो। तत्र वाराहिं बिभ्रतिं तनुं नारसिंहि नृसिंहस्य बिभ्रति सदृशं वपुः प्राप्ता तत्र षटाक्षेप चित्त नक्षत्र संहतिः वज्रहस्ता तथैवैन्द्री गदराजो परिस्थितः प्राप्ता सहस्रनयना यथा शक्रस्तथैव सा ततः परिवृतस्ताभिः कृशानो देवशक्तिभिः हन्येतामसुरा शीघ्रं मम प्रीत्याह चण्डिकां ततो देवी शरीरात्तु विनिष्क्रान्तातिभीषणा चण्डिका शक्तिरत्युग्रा शिवा सतनिनादिनी साचाः धूम्रजटिल मिशानमपराजिता दूतत्वं गच्छ भगवन् पार्श्वं शुम्भ निशुम्भयोः ब्रूहि शुम्भं निशुम्भं च दानवावतिगर्भितौ यच्चान्य दानवास्तत्र युद्धाय समुपस्थितः। त्रैलोक्यमिन्द्र लभतां देवः सन्तु हविर्भुजः योऽयं प्रयात पातालं यदि जीवितुमिच्छत बलावले पादथ चेद् भवन्तो युद्धकाङ्क्षिणः तदा गच्छत तृप्यन्तु मत्सिवा पिशितेन वः यतो निर्युक्त दौतेन त्वया देव्या शिवा स्वयं शिवदूतीति लोकेऽस्मिंस्ततः सा ख्यातिमागता तेऽपि श्रुत्वा वचो देव्यः सर्वख्यातं महासुरः अमर्षापुरिता जग्मुर्यत्र कात्यायनी स्थिता ततः प्रथममेवाग्रे सरसक्त्यष्टिविष्टिभिः बभर्षुरुद्धतामर्षास्तां देवी ममरारयः साततान् रहितान् स्बाणन् शूलशक्ति परस्वधान् चिच्छेदलीलया ज्ञात धनुर्मुक्तिर्महेश्वभिः तस्याग्रस्तथा काली शूलपात विदारितान् खटवाङ्गपथितांस्तारिन् कुर्वतीत्यतरत्तदा कमण्डलो जलाक्षेप हतभ्रियन् हतौजसः ब्राह्मणी चाकरोच्छत्रून् येन येन स्म धावती माहेश्वरी त्रिशूलेन तथा चक्रेण वैष्णवी दैत्यान्जघान कौमारी तथा शक्त्यातिकोपना ऐन्द्रीकुलीशपातेन शतशो दैत्यदानवः पितृविदारिता पृथ्व्या रुधिरौघपर्वर्षिणः तुण्डप्रहार विध्वंस्ता द्रष्टाग्रशतवर्षसः वराहमूर्त्यनपतं चक्रेण च विदारितः नखैर्विदारितास्तान्यन् भक्षयन्ति महासुरान् नारसिंही चचाराजौ नादापूर्णदिगम्बरा चण्डाट्टहासैरसुरः शिवदूत्यातिदूषितः पेतुः पृथिव्यां पतितांस्
तांसखादा तत्सायदा इति मात्रिगणं क्रुद्धं मर्दयन्तं महासुरान् दृष्टाभ्युपायर विविधैर नेसुर देवारिसैनिकः पलायन परान् दृष्ट्वा दैत्यान् मात्रिगणार्दितान् युद्धमभ्ययो क्रुद्धो रक्तबीजो महासुरः रक्तबिन्दुर्यया भूमौ पतत्यस्य शरीरतः समुत्पतति मेदिन्यं तत्परमाणास्तदासुरः यूदे सगदा पाणिरिन्द्रशक्त्या महासुरः ततश्चन्द्रीसुवज्रेण रक्तबीज मताडयेत् कुलिसेना हतस्त्यासु बहुशुश्रावशोणितं समुहत्तस्तु ततो योधास् तद्रूपास्तत्पराक्रमः यावन्तं पतितास्तस्य शरीराद्रक्तबिन्दवः तावन्तं पुरुषा जातस्तद्वीर्यबलविक्रमः ते चापि युधुस्तत्र पुरुषा रक्तसम्भवः समं मातृभिरत्युग्र शस्त्रपातातिभीषणम् पुनः स वज्रपातेन शतमस्य शिरो यदा वः रक्तं पुरुषास्ततो जातः सहस्रशः वैष्णवी समरे चैनं चक्रेण विजगानः गदया ताडयामास ऐन्द्रीं तम सुरेश्वरं वैष्णवीचक्रभिन्नस्य रुधिरस्त्रावसम्भवैः सहस्रशो जगद्व्याप्तं तत्प्रमाणैर्महासुरैः शक्त्या जगान कौमारी बाराहिता तथासिना माहेश्वरी त्रिशूलेन रक्तबीजं महासुरम् स चापि गदया दैत्यः सर्व एव हनत् पृथक् मातृकोपसमाविष्टो रक्तबीजो महासुरः तस्य हतस्य बहुधा शक्तिशूलादिभिर्भुवि पपात यो वै रक्तौघस्तेना सतसोऽसुरः तैश्चासुरा सृशम्भूतैरसुरैः सकलं जगत् व्याप्तमासीत् ततो देव भयमाजग्मुरुत्तमं तान् विषण्णां सुरान् दृष्ट्वा चण्डिका प्रहसत्वरा उवाच कालीं चामुण्डे विस्तृणं वदनं कुरु मच्छस्त्रपात सम्भूतान् रक्तबिन्दु महासुरान् रक्तबिन्दुः प्रतीक्षत्वं वक्रेणानेन वेगिन वचयन्ति चारणे तदुत्पन्ना महासुरान् एवमेष क्षयं दैत्यः क्षीणरक्तो गमिष्यति भक्ष्यमाणास्त्वया चोग्रा न चोत्पत्यन्ति चापरे इत्युक्त्वा तां ततो देवी सुलेना भिजगानतं मुखेन काली जगृही रक्तबीजस्य शोणितं ततो सा वाजगानाथ गदया तत्र चण्डिकां न चास्य वेदनां चक्रे गदापातोल्पिकामपि तस्या हतस्य देवात्तु बहुशुश्रावशोणितम् एतस्तस्तत्र वक्त्रेण चामुण्डा सम्प्रतीक्षति मुखे समुद्गता यस्य रक्तपातान् महासुरः तांसकादाथ चामुण्डा पपौ तस्य च शोणितं देवी सुलेन वज्रेण बाणैरसीभिष्टिभिः जगान रक्तबीजं तं चामुण्डा पीतशोणितं सपपात मही पृष्ठे सहस्रा सङ्घ समाहतः निरतस्य मही पाल रक्तबीजो महासुरः ततस्ते हर्षमतुल मवापुस्त्री दशा नृप तेषां मातृगणो जातो ननता श्रीं मधोद्धतः ॐ श्री मार्कण्डे पुराणे सावणिकमन्मन्तरे देवी महात्म्ये रक्तबीजो नाम अष्टमोत्सव श्री दुर्गायै नमः। अब नवमोत्सव ध्यानं फुलेराज जोड्नु अगाडिको चढाइदिनु। ॐ बन्धुक काञ्चन निभं रुचिराक्षमालां पाशाङ्कुशौ च वरदां निजबाहुदण्डैः बिभ्राणमिन्दुसकलाभरणं त्रिनेत्र मर्धाम्बिके समनिशं वपुराश्रयामि। ॐ राजोवाच विचित्रमिदमाख्यातं भगवन् भवता मम देव्यश्चरितमाहात्म्यं रक्तबीजपदाश्रितं भूय क्षम्यहं श्रोतुं रक्तबीजी निपातिते चकार शुम्भ यत्कर्म निशुम्भश्चाति कोपनः। ऋषिरुवाच चकार कोपमतुलं रक्तबीजे निपातिते शुम्भासुरो निशुम्भश्च हतेष्वन्येषु चाहवे हन्यमानं महासैन्यं विलोक्यामर्षमुद्वहन् अभ्यधावन्निशुम्भोऽथ मुख्यया सुरसेनया तस्याग्रतस्तथा पृष्ठे प्राचयोस्स महासुरः सन्द्रष्टौष्टपुटः क्रुद्धः हन्तुं देवीमुपाययुः। आजगाम महाव्रीयः शुम्भोऽपि सबलैर्वृतः निहन्तुं चण्डिकां कोपात् कृत्वा युद्धं तु मातृभिः। ततो युद्धमति वासिद्देव्य शुम्भनिशुम्भयोः सरवर्षमति भोग्रं मेघयोरिव वर्षतोः चिच्छेदांस्तां छरांस्ताभ्यां चण्डिका स्वसरोत्करैः ताडयामास चाङ्गेषु शस्त्रौ घैरसुरेश्वरौ निशुम्भो निशितं खड्गं चर्म चादय सुप्रभम्
అతాళయన్ మూర్ధిం సింహం దివ్యవాహనముత్తమం తాడిదేవాహనే దేవి శూరప్రేణాసిముత్తమం నిశుంభస్యాసుచిచ్ఛేద సర్మసప్యాష్టచంద్రకం చిన్నే చర్మాణి ఖడ్గే చ శక్తిం చిక్షేప శోశుర తమాప్యస్యద్విధా చక్రే చక్రేణాభిముఖాగతం కోపాజ్ఞాతో నిశుంభోథ శూలం జగ్రాహ దానవ ఆయాతం ముష్టిపాతేన దేవి తచ్చాప్యచూర్ణయత్ అవిద్యాథ గదాంశోపి చిక్షేప చండికాం ప్రతి సాపి దివ్యత్రిశూలేన భిన్య భస్మత్వమాగత తతః పరశుహస్తం త మాయంతం దైత్యపుంగమం ఆహత్య దేవి వాణౌఘై రపాతయేత భూతలే తస్మిన్ నిపతితే భూమౌ నిశుంభే భీమ విక్రమే భాతయ్యర్తీవ సంక్రుద్ధః ప్రపేతో హంతుమంబికాం సరథస్త తథాత్యుచ్చైర్ గృహీత పరమాయుధైః భూజైరిష్టాభిరస్తుల్యైర్ వ్యప్యశేషం బభౌ నవః తమాయంతం సమాలోక్య దేవీ శంఖమవాదయేత్ జ్యా శబ్దం చాపి ధనుషాశ్చకారాతీవ దూషహం పురయామాస కకుబో నిజ ఘంటాస్వనేన చ సమస్త దైత్య సైన్యానాం తేజో వధ విధాయిన తథ సింగో మహానాదస్త్యాజీ తేవ మహామదహి పురయామాస గగనం గాం తథైవ దిశో దశ తతః కాళీ సముత్పత్య గగనం శమ తాడయేత్ కరాభ్యాం తన్నినాదేన ప్రాక్ష్వో నాస్తేతిరోహితః అట్టట్టః సమశివం శివధూతి చకారః తైశబ్దైరస్త్రేషు శుంభః కూపం పరం యయౌ దురాత్మం తిష్ట తిష్ఠేతి వ్యదహారాంబికా యదా తదా జయతే విహితం దేవైరాకాశ సంస్థితైః శుంభేనాగత్య యా శక్తిర్ముక్త జ్వాలాతిభీషణ ఆయంతిం వన్నికూటాభా సా నిరస్తా మహుల్కయా సింహనాదేన శుంభస్య వ్యాప్తం లోకత్రయాంతరం నిర్ఘాతని స్వనో ఘోరో నిజవానవనీపతే శుంభముక్తాంసరాన్ దేవి శుంభ తత్ప్రతిహాచ్ఛరాన్ చిచ్ఛేదశోసరైరుగ్రైర్ శతశోథ సహస్రశః తథ సా చండికా క్రుద్ధా స్వేలనాభిజగానతం స తదా విహతో భూమౌ మూర్ఛితో నిపతాతః తః సా చండికా క్రుద్ధా స్వేలనాభిజగానతం స తదా విహతో భూమౌ మూర్ఛితో నిపపాతః తతో నిశుంభ సంప్రాప్య చేతనా మాత్రకార్ముకః ఆజఘాన శరీర్దేవీం కాళీం కేసరిణాం తథా పూనశ్చ కృత్వా బహునా మయూతం దనుజేశ్వరః చక్రాయుధేన దితిజస్ సాధయామాస చండికాం తతో భగవతీ క్రుద్ధా దుర్గా దుర్గతినాశిని చిచ్ఛేద తాని చక్రాణి సోసరైః సాయకాస్తతాన్ తతో నిశుంభ వేగేన కదమాదాయ చండికాం అభ్యధావత వైహంతం దైత్యసేనా సమావృతః తస్య పతత ఏవాసు గదాం చిచ్ఛేద చండికా ఖడ్గేన సితధారేణ సస శూలం సమాదదే శూలహస్తం సమాయంతం నిశుంభ మమదార్దనం హృదిం వివాత శూలేన వేగాభిద్ధేన చండికా భిన్నస్య తస్య శూలేన హృదయాన్ని శ్రుతో పరః మహాబలో మహావ్రీయస్తిష్టేతి పురుషో వదన్ తస్య నిష్క్రామతో దేవి ప్రహస్య సవనత్తతః శిరచిచ్ఛేద ఖడ్గేన తతో సా ఓపతద్భువి తతః సింహశ్చఖాద్యోగ్రం దృష్టాక్షుణ్ణ శిరోధరాన్ అసురాంస్తాం తథా కాళీ శివధూతి తథా పరాన్ కౌమారీ శక్తి నిర్భిన్నః కేచిన్నేషు మహాసురః బ్రాహ్మణీ మంత్రపూతేన తోయన్నాన్యే నిరాకృతః మాహేశ్వరీ త్రిశూలేన భిన్నా పేతుస్తథా పరే వారాహితున్న ఘాతేన కేచిత్ సూర్ణీకృతా భువి ఖండం ఖండం చ చక్రేణ వైష్ణవ్య దానవః కృతః వజ్రేణ చైంద్రియహస్తాగ్ర విముక్తేన తథా పరే కేచిద్ దినేశుర అసురః కేచిద్ నష్టః మహాహవాత్ భక్షితాశ్చా పరే కాళీ శివదూతి మృగాధిపైః ఓం శ్రీ మార్కండేయ పురాణే సావర్ణికే మన్మంతరి దేవి మహాత్మే నిశుంభ నామ నవమోత్సవ శ్రీ దుర్గాయై నమః. त्यो फूल चढाइदिनुहोस्. अब हामीले दशमोत्सव पाठ गर्छौँ. ध्यानम् ओम उत्तप्त हेम रुचिराम रविचन्द्रवन्नी नेत्राम धनुस्सरयुतां कुशपाशशूलं रम्यैर्भुजैश्च दधतीं शिवशक्तिरूपां कामेश्वरीं मृदि भजा मृदितेन्दुलेखां. ओम ऋषिरुवाच निशुम्भं निहतं दृष्ट्वा भ्रातरं प्राणसंमितम् హన్యమానం బలం చైవ శుంభః క్రుద్ధో బ్రవిద్వచః బలావలే పాదుష్టే త్వం మా దుర్గే గర్వమావహ అన్యసాం బలమాశ్రిత్య
युद्धसे याति मानिनी यद्युवाच एकै वाहं जगत्यत्र द्वितीया काममा परा पश्यता दृष्ट मय्येव विसन्त्यो मद्विभूतयः ततः समस्तस्ताद्येभ्यो ब्राह्मणी प्रमुखालयं तस्य देव्यस्तनो जेग्मु रेकै वासी तदाम्बिका देव्युवाच अहं विभूत्य बहुभि रिहरूपर्यदा स्थिता तत्संहृतं मयैकैव तिष्ठाम्याजौ स्थिरो भव ऋषिरुवाच ततः प्रवृद्धते युद्धं देव्यः शुम्भस्य चोभयोः पश्यतां सर्वदेवानाम् असुराणां च दारुणं सर्वर्षैस्थितैस्तस्त्रैस्तथास्त्रैश्चैव दारुणैः तैर्युद्धमवुद्भूयः सर्वलोकभयङ्करम् दिव्यान्यस्त्राणि शतसु मुमुचे यन्त यथाम्बिका भवञ्जतानि दैतेन्द्रस्तत्प्रतिघातकर्त्रिभिः मुक्तानि तेन शास्त्राणि दिव्यानि परमेश्वरी भवञ्च लीलयवोग्र हुङ्कारोणोच्चारणादिभिः ततः सरसतर्देवी माच्छादयत सोऽसुरः सापि तत्कुपिता देवी धनुच्छिच्छेद चेषुभिः छिन्ने धनुषि दैतेन्द्रस्तथा शक्तिमथा ददे शिक्षेद देवी चक्रेण तमप्यस्य करे स्थितां ततः खड्गमुपादाय शतचन्द्रं च भानुमत् अभ्यधावत् तदा देवीं दैत्यनामधिपेश्वरः तस्या पतत एवासु खड्गं शिक्षेद चण्डिका धरर्मुक्तैः शीतैर्बाणैर्चर्मचार्ककरामलं हताश्वः स तदा दैत्यश्छिन्न धन्वा विसारथिः जग्राहमुद्गरं घोर मम्मिका निधनोद्धतः चिच्छेदापततस्तस्य मुद्गरं निशितैसरैः तथापि शोभ्यधावत्तां मुष्टिमुद्यस्य वेगवान् स मुष्टिस्पातयामास हृदये दैत्यपङ्गवः देव्यस्तं चापि सा देवी तिलिनोरस्य ताडयेत् तलप्रहारविहतो निपतात महीतले स दैत्यराजः सहसा पुनरेव तथोत्थितः उत्पत्य च प्रगृह्योच्चैर्देवीं गगनमास्थितः तत्रापि सा निराधार युधे तेन चण्डिका नियुद्धं खे तदा दैत्य चण्डिका च परस्परं चक्रतुः प्रथमं सिद्ध मुनिविस्मयकारकं ततो नियुद्धं सुचिरं कृत्वा तेनाम्बिका सह उत्पात्य रामयामास चिक्षेप धरणीतले स क्षिप्तो धरणीं प्राप्य मुष्टिमुद्यम्य वेगितः अभेधावत दुष्टात्मा चण्डिका निधनेच्छया तमायान्तं ततो देवी सर्वदैत्ये जनेश्वरं जगत्यां पातयामास भित्वा शूलेन वक्षसि सगतासुपपातुर्भ्यां देवी शूलाग्रवीक्षतः चालयन् सकलां पृथ्वीं साभ्यदीपां सपर्वतां ततः प्रसन्नमखिलं हते तस्मिन् दुरात्मनि जगत्स्वस्थ्यास्तमतीबाप निर्बलं चाभवन्नवः उत्पातमेघः शुल्काये प्रागं संस्थे समं ययुः सरितो मार्गवाहिन्यस्तथा संस्तत्र पातिते ततो देवगणः सर्वे हर्षनिर्भरमानसः स बभुभुर्निहते तस्मिन् गन्धर्वालयितं जगुः अवादयंस्तथैवान्ये न निर्तुश्चाप्सुरो गणः बभुः पुण्यस्तथा वात सुप्रभो दिवाकरः जज्वलुश्चाग्रयः शान्ता शान्तास्तिक् जनितस्वनः ॐ श्री मार्कण्ड्यपुराणे श्रवणिकमन्मन्त्रे देवी महात्म्ये शुम्भव नाम दशमोत्सव श्री दुर्गायै नमः। फुल चढाइदिनुहोस्। नमस्कार गर्नुहोस्। अथ एकादशोत्सवः ध्यानम् बालरविद्युतिमिन्दुकिरीटां तुङ्गकूचां नयनत्रययुक्तां स्मेरमुखीं परदाङ्कुशपाशा भीतिकरां प्रभजे भुवनेशीं। ॐ ऋषिरुवाच देव्याः ते तत्र महासुरेन्द्रे सेन्द्रः सुरा वह्निपुरोगमास्तां कात्यायनीं तुष्टुभुरिष्टलाभात् विकासि वक्राब्ज विकासितासः देवी प्रपन्नार्ति हरे प्रसीद प्रसीद मातर जगतोऽखिलस्य प्रसीद विश्वेश्वरि पाहि विश्वं त्वमीश्वरी देवी चराचरस्य आधारभूता जगतस्त्वमेका महीस्वरूपेण यतस्थितासि अपां स्वरूपास्थितया त्वयैत दाप्यायते कृष्णमलङ्गव्रिये त्वं वैष्णवी शक्तिरन्तव्रिया विश्वस्य बीजं वरमासि माया सम्मोहितं देवि समस्तमेतत्
त्वम्बै प्रसन्ना भूमिमुक्ति हेतुः विद्यः समस्तास्तव देवि भेदः स्त्रियः समस्ता सकला जगत्सु त्वयैकया पूरितमम्बयैतत् काति स्तुतिः स्तव्य परा परोक्तिः सर्वभूता यदा देवी स्वर्गमुक्तिप्रदायिनी त्वं स्तुता स्तूयते का वा भवन्तु परमुक्तयः सर्वस्य बुद्धिरूपेण जनस्य हृदि संस्थिते स्वर्गापवर्गदे देवी नारायणी नमोस्तुते कला काष्ठादिरूपेण परिणाम प्रदायिनी विश्वस्य परतो शक्ते नारायणी नमोस्तुते सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोस्तुते सृष्टिस्थितिविनाशानां शक्तिभूते सनातनी गुणाश्रये गुणामये नारायणी नमोस्तुते शरणागत दीनार्थ परित्राण परायणे सर्वस्यार्थी हरे देवी नारायणी नमोस्तुते हंसयुक्त विमानस्थे ब्राह्मणी रूपधारिणी कौशाम्बः हरिके देवी नारायणी नमोस्तुते त्रिशूल चन्द्राहिधरे महावृषभवाहिनी माहेश्वरी स्वरूपेण नारायणी नमोस्तुते मयूरकुकुट वृत्ते महाशक्तिधरे नगे कौमारी रूप संस्थाने नारायणी नमोस्तुते शङ्खचक्रगदाश्रङ्गगृहीत परमायुधे प्रसिद्ध वश्मीरूपे नारायणी नमोस्तुते गृहीतोग्र महाचक्रे द्रष्टोद्धत वसुन्धरे वराहारूपिणी शिवे नारायणी नमोस्तुते नरसिंहरूपेणोग्रेण हन्तुं दैत्यान् कृतोद्यमे त्रैलोक्यात्राणसहिते नारायणी नमोस्तुते किरीटिनी महाव्रजे सहस्रनयनोज्ज्वले वृत्रप्राणहरे चैन्द्री नारायणी नमोस्तुते शिवदूतीस्वरूपेण हतदैत्य महाबले घोररूपे महारावे नारायणी नमोस्तुते द्रष्टाकरालवदन शिरमालाविभूषणे चामुण्डचण्डमथने नारायणी नमोस्तुते लक्ष्मीलज्जे महाविद्ये श्रद्धे पुष्टिस्तवे ध्रुवे महारात्रि महाविद्ये नारायणी नमोस्तुते मेधे सरस्वती बरे भूतिबाभ्रवितामसि नियते त्वं प्रसीदेशे नारायणी नमोस्तुते सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भयभ्यस्त्रायिनो देवी दुर्गे देवी नमोस्तुते एतत्ते वदनं सौम्यं लोचनत्रयभूषितं पातु नः सर्वभीतिभ्यः कात्यायिनी नमोस्तुते ज्वालाकरालमत्युग्र मशेषासुरसूदनं त्रिशूलं पातु नो भीतिर्भद्रकाली नमोस्तुते हीनस्ति दैत्यतेजांसि सोनेनापुर्यया जगत् सा घण्टा पातु नो देवी पापिभ्यो नः सुतानिव असुराश्रिग्वशा पङ्क चर्तितस्ते करज्ज्वलः शुभाय खड्गो भवतु चण्डिके त्वं नता वयम् ॐ रोगानशेषान्नपहंसि तुष्टा रुष्टादुकामान् सकलानभीष्टान् त्वमाश्रितानां न विपन्नराणां त्वमाश्रितं ह्याश्रयतां प्रयन्ति एतत्कृतं यत्कदनं त्वयाद्य धर्मद्भिषां देवि महासुराणां रूपैरनेकैर्बहुधात्ममूर्तिं विद्या सुशास्त्रेषु विवेकदीपेषु वाद्येषु वाक्येषु चका त्वदन्य ममा त्वगर्तेति महान्धकारे बिभ्रामयत्ते तदतीव विश्वं रक्षांसि यथोग्रविशास्तनागा यत्र रयो दस्यु बलानि यत्र दावानलो यत्र तथाब्धि मध्ये तत्र स्थिता त्वं परिपासि विश्वं विश्वेश्वरि त्वं परिपासि विश्वं विश्वात्मिका धारयेशीति विश्वं विश्वेशवन्द्या भवन्ति विश्वाश्रया ये त्वयि भक्ति नम्रः देवी प्रसीद परिपालयनोरिभीतेर् नित्यं यथा सुरवधादधुनैव सद्यः पापानि सर्वजगतां प्रशमं नयासु उत्पातपाकजनितांश्च महोपसर्गान् प्रणतानां प्रसिद्धत्वं देवी विश्वार्थिहारिणी त्रैलोक्यावासिनामिड्ये लोकानां वरदा भव देवी वाचा वरदाहं सुरगणा वरं यन्मनसेच्छथ तं वृणीध्वं प्रेक्ष्यामि जगतामुपकारकम् देवा ऊचुः सर्वबाधा प्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव त्वया कार्यमस्मद्वैरी विनाशनं देव्युवाच वैवस्वतेऽन्तरे प्राप्ते अष्टाविंशतिमे युगे शुम्भो निशुम्भ चैवान्यात्मुत्पश्यत्ये महासुरौ नन्दगोपगृहे जाता यशोदा गर्भसम्भवा ततस्थौ नाशयिष्यामि विन्ध्याचलनिवासिनी पुनरप्याति रौद्रेण रूपेण पृथिवीतले अवतीर्य हनिष्यामि वैप्रचित्तांस्तु दानवान् पचयन्त्यश्च तानुग्रान् वैप्रचित्तान् महासुरान् रक्ता दन्ता भविष्यन्ति दामिडी कुसुमोपमः
तत्त्वमाम देवताः स्वर्गे मर्त्यलोके च मानवः सुवन्तो व्यावहरिष्यन्ति सततं रक्तदन्तिकां भूयश्च शतवार्षिक्या मनावृष्ट्या मनाम्भसि मुनिभिः संसदा भूमौ सम्भविष्याम्ययोनिजा तथा सतेन नेत्राणां निरीक्ष्यामि यन्मुनिं कृतयिष्यन्ति मनुजः सताक्षीमिति मां कृततः ततोऽहमखिलं लोकमात्मदेह समुद्भवैः भरिष्यामि सुरा साकैरावृष्टे प्राणधारकैः साकम्भरीति विख्यातिं तदा यम्याम्यहं भुवि तत्रैव च वदिष्यामि दुर्गमाख्यं महासुरं दुर्गादेवीति विख्यातं तन्मे नाम भविष्यति पुनस्सहं यदा भीमं रूपं कृत्वा हिमाचले रक्षांसि भत्सयिष्यामि मुनीनां त्राणकारणात् तदा मां मुनयः सर्वे स्वस्यन्त्या नम्रमूर्तयः भीमादेवीति विख्यातं तन्मे नाम भविष्यति यदा रुणाख्यस्त्रैलोक्ये महाबाधं करिष्यति तदहं ब्राह्मणं रूपं कृत्वा सङ्खीयषट्पदं त्रैलोक्यस्य हितार्थाय वदिष्यामि महासुरं भ्रामरीति च मां लोकास्तदा तोष्यन्ति सर्वतः तदा इत्थं यदा यदा बाधा दानवत्था भविष्यति ॐ तदा तदा अवतीर्ण्याहं करिष्याम्यरिक्षंक्षयम् ॐ श्रीमार्कण्ड्यपुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये देव्यस्तुतिर्नामैकादशोत्सवः श्री दुर्गायै नमः। अव द्वादशोत्सव सबै फुल्लराजणो अथ द्वादशोत्सवः ध्यानम् ॐ विद्युद्दाम समप्रभां मृगपतिस्कन्धस्थितां भीषणां कन्याभिः करवालखेटविलसद्धस्थाभिरा सेवितां हस्तैश्चक्रगदाशिखेटविशिखां चापं कुणं तर्जनीं बिभ्राणामललात्मिकां शशिधरां दुर्गां त्रिनेत्रां भजे। ॐ देवी उवाच यभिस्तवश्च मां नित्यं स्तोष्यस्येय समाहितः तस्यहं सकलां बाधां नाशयिष्याम्यसंशयं मधुकैटवनाशं च महिषासुरघातनं कीर्तयिष्यन्ति ये तद्वद्वधं शुम्भनिशुम्भयोः अष्टम्यां च चतुर्दश्यां नवम्यां चैकचेतसः स्रस्यन्ति चैव ये भक्त्या मम माहात्म्यमुत्तमं न तेषां दुष्कृतं किञ्चित् दुष्कृतोत्था न चापदः भविष्यन्ति न दारिद्र्यं न चैवेष्टाभियोजनं शत्रुतो न भयं तस्य दस्युतो वा न राजतः न शस्त्रा नालतो योगात् कदाचित् सम्भविष्यति तस्मान्मयमयितमाहात्म्यं पठितव्यं समाहितैः श्रोतव्या च सदा भक्त्या परं स्वस्थहीनं हितात् उपसर्गान् शेषास्तु महामारी समुद्भवान् तथा त्रिविधमुत्पातं माहात्म्यं समयन् मम यत्र तत्पठ्यते सम्यन् नित्यमायातने मम सदा न तद्विमुक्ष्यामि सान्निध्यं तत्र मे स्थितम् बलिप्रदाने पूजायाम् अग्निकार्ये महोत्सवे सर्वं ममैतचरितं मुच्चार्यं श्राव्यमेव च जनता जनता वापि बलिपूजां तथा कृतं प्रतिशिक्ष्याम्यहं तृतीया बह्निहोमं तथा कृतं शरत्काले महापूजा क्रियते या च वार्षिकी तस्यां ममैतन्माहात्म्यं श्रुत्वा भक्ति समन्वितः सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्य मत्प्रसादेन भविष्यति न संशय। यो महात्म्य सुन्नेवालालाई विशेष गरेर शरद ऋतुमा अर्थात् यो दशैँमा श्रवण गर्नेवाला भक्तलाई सर्वबाधाबाट मुक्त गरिदिन्छु भनेर भगवतीले आशीर्वाद दिनुभएको छ। त्यसैले हामीले अहिले यो समयमा विशेष रूपमा सुन्दैछौँ, सधैँ सुन्नुहोला भक्तहरूले। ॐ श्रुत्वा ममै तन्माहात्म्यं तथा चोत्पत्तय शुभः पराक्रमं च युद्धेषु जायते निर्भय पुमान् ऋपव संशयं यान्ति कल्याणं च उपपद्यते नन्दते च कुलं वंशं माहात्म्यं मम श्रेणतां शान्तिकर्मणि सर्वत्र तथा दुःस्वप्नदर्शने ग्रहपीडासु चोग्रासु माहात्म्यं शृणुयान् मम उपसर्गः समं यान्ति ग्रहपीडाश्च दारुण दुःस्वप्नं च निभृदृष्टं सुस्वप्नम् उपजायते बालग्रहभिभूतानां बालानां शान्तिकारकं सङ्घातभेदे च नृणां मैत्रीकरणमुत्तमं दुर्वृत्तानामशेषाणां बलहानिकरं परं रक्षोभूतपिशाचानां पठनाद्देवनाशनं सर्वं ममैतन्माहात्म्यं मम सन्निधिकारकं पशुपुष्पार्घधूपैश्च गन्धदीपैस्तथत्तमै विप्राणं भोजनैर्होमैः प्रक्षणीयैरहर्निशम् अन्यैश्च विविधैर्भोगैर्प्रदानैर्वत्सरेण या प्रीतिर्मी क्रियते सास्मिन्
सुकृत सुचरिते श्रुते श्रुतम हरसि पापानि तथा योग्यम प्रयच्छति रक्षाम करोति भूतेभ्यो जन्मनाम कृतनम मम युद्धे सुचरितम यन्मे दुष्ट दैत्य निवारणम तस्मिन् श्रुते वैरिकृतम भयं पुंसाम न जायते यस्माभिः स्तुयते यस्य यस्य ब्रह्मर्षिभिः कृतः ब्राह्मणा च कृतस्तास्तु प्रयच्छन्ति शुभां मतिं अरण्ये प्रान्तरे वापि दावाग्नि परिवारितः तस्योभिर्वावृतः शून्ये गृहीतो वापि शत्रुभिः सिंहव्याघ्रानु यातो वा वने वा वनहस्तिभिः राज्ञं क्रुद्धेन चाज्ञप्तो बन्ध्यो बन्धगतोऽपि वा अघूर्णितो वा तेन स्थितं पोते महारणवे पतसु चापि शस्त्रेषु संग्रामे भृशदारुणे सर्वबाधासु घोरासु व्यदनाभ्यर्दितोऽपि वा स्मरन् ममैतच्चरितं नरो मुञ्चेत सङ्कटात् मम प्रभावात् सिंहाद्या दशिवो वैरिणस्तथा दुरादेव पलायन्ते स्मरतश्चरितं मम ऋषिरुवाच इत्युक्ता सा भगवती चण्डिका चण्डविक्रमा पश्यतामेव देवानां तत्रैवान्तारधीयत तेऽपि देवा निरातङ्कः स्वाधिकारान् यथा पुरा यज्ञभागभुजः सर्वे चक्रुर्विनिहतारयः दैत्यस्य देव्य निहते शुम्भे देव रिपौ युधि जगद्विध्वंसिनी तस्मिन् मोहोग्रे तुलविक्रमे निशुम्भे च महाभिर्ये शेषा पातालमायुः एवं भगवती देवी सा नित्यापि पुनः पुनः सम्भूय कुरुते भूप जगतः परिपालनं तय तन्मोह्यते विश्वं सैवं विश्वं प्रसूयते सा याचिता च विज्ञानं तुष्टा ऋद्धिं प्रयच्छति व्यातं तयैक सकलं ब्रह्माण्डं मनुजेश्वरं महाकाले महाकाले महामारी स्वरूपया शैवकाले महामारी शैव सृष्टिर्भवत्यज स्थितिं करोति भूतानां शैवकाले सनातनी भवकाले नृणां शैव लक्ष्मीर्वृद्धिप्रदा गृहे शैवभावे तथा लक्ष्मीर्विनाशायोपजायते स्तुता सम्भुजिता पुष्पैर्धूपगन्धा देवीस्तथा ददाति वित्तं पुत्रांश्च मतिर्धर्मे गतिं शुभां श्री मार्कण्डेय पुराणे सावर्णिके मन्मन्तरे देवी महात्म्ये फलस्तुतिर्नाम द्वादशोत्सव श्री दुर्गायै नमः। अथ त्रयोदशोत्सवः ध्यानं फुल्लिनुस् तो चढाइदिनुस् अगाडिको र फेरि फुल्लिनु। ओम बालार्क मण्डलाभासं चतुर्बाहुं त्रिलोचनां पाशाङ्कुशबरा भीतिर्धारयन्तीं शिवां भजे। ओं ऋषिरुवाच एतत्ते कथितं भूप देवी माहात्म्यमुत्तमम् एवं प्रभावसा देवी येदं धार्यते जगत् विद्या तथैव क्रियते भगवद् विष्णुमायया तया त्वमेष वैश्यश्च तथैवान्ये विवेकिनः मोहन्ते मोहान्ते महिताश्चैव मोहमेष्यन्ति चापरे तामपैति महाराज शरणं परमेश्वरीम् आराधिता शैव नृणां भोगस्वर्गापवर्गदा। मार्कण्डे उवाच इति तस्य वचः श्रुत्वा सुरथः स नराधिपः प्रणिपत्य महाभागं तं ऋषिं संस्थितव्रतं निर्विष्णोति ममत्तेन राज्यपहरणेन च जगाम सद्यस्तपसे स च वैश्यो महामुने सन्दर्शनार्थाय मम्बाया नदीपुलिन संस्थितः स च वैश्यस्तपस्तेऽपि देवी सूक्तं परं जपन् तौ तस्मिन् पुलिने देव्यः कृत्वा मूर्तिं महिमयीम् अर्हणाचक्रतुस्तस्य पुष्पधूपाग्नितर्पणैः निराहारौ यताहारौ तन्मनस्कौ समाहितौ ददुस्तस्थौ बलिं चैव निजगात्रा श्रीक्षितम् एवं समाराधयतु स्त्रीभिर्वर्षर्यतात्मनोः परितुष्टा जगद्धात्री प्रत्यक्षं प्राह चण्डिका भगवती दुर्गा की जय। कुलन देवी उवाच यत् प्रार्थ्यते त्वया भूप त्वया च कुलनन्दन मत्तस्तत्प्राप्यतां सर्वं परितुष्टा ददामि तत् मत्तस्तत्प्राप्यतां सर्वं परितुष्टा ददामि तत्। मार्कण्डेय उवाच ततो ब्रवे नृपोजाज्यन् मविभ्रंस्यन्यजन्मनि अत्रैव च निजं राज्यं हतशत्रुबलं बलात् स्वपि वैश्य ततो ज्ञानं ब्रवे निर्विष्णमानसः ममत्याहमितिः प्राज्ञः सङ्गविच्युतिकारकं देव्युवाच स्वल्पैरहो विनिर्पते स्वं राज्यं प्राप्स्यते भवान् हत्वा रिपूनस्खलिलं तव तत्र भविष्यति मृतश्च भूय सम्प्राप्य जन्म देवाद्विवस्वतः सावर्णिको नाम मनुर्भवान् भुवि भविष्यति वैश्यवर्य त्वया यश्च वरस्मत्त्वोऽभिवांसितः
तं प्रयच्छामि संसिद्ध्यै तव ज्ञानं भविष्यति। मार्कण्डेय उवाच इति दत्त्वा तयोर्देवी यथा भीलासितं वरं बभूवान्तर्हिता सद्यो भक्त्या ताभ्यामभिष्टुता। एवं देव्यवरं लब्धा सुरथा क्षत्रियर्षभः सूर्यजन्मसमासाद्य सावरिणिर्भविता मनुः। एवं देव्यवरं लब्धा सुरथा क्षत्रियर्षभः सूर्यजन्मसमासाद्य सावरिणिर्भविता मनुः। क्लीं ओं श्री मार्कण्डेय पुराणे सावर्णिके मन्मन्तरे देवी महात्म्ये सुरथवैश्ययोर्वरप्रदानं नाम त्रयोदशोत्सवः। बोले दुर्गा भवानी माता की जय, दुर्गा सप्तशती चण्डी की जय, शून्य श्रोताहरूको जय, नवदुर्गा भगवती को जय, ऋषिश्वर महाराज को जय, मार्कण्डेय महाराज को जय, समस्त भक्तवृन्दहरूको जय। जय जय शेरवालिए दुःख हर रोग हर कष्ट हर आपत्ति हर, जय जय दुर्गा भवानी। सबैलाई भगवतीको कृपा होस्, सबै सबैका मनोकामनाहरू भगवतीले परिपूर्ण गरिदिनुहोस् भन्ने कामना गर्दै जति सकिन्छ हामीले यसलाई आवृत्ति गर्दै श्रद्धा साथ घरमा गुन्जाउनु होला, घरमा सुन्नु होला। जय जय दुर्गे भवानी, जय जय आमा।